निधाय हृदि विश्वेशं विधाय गुरुवंदनं बालानां सुखबोधाय क्रियते तर्कसंग्रहः। ओं नमः कणाद गौतमादिभ्यः तर्कविद्यासंप्रदायकर्तृभ्यः वंशऋषिभ्यः नमो महद्भ्यो गुरुभ्यः। अद्य न्यायशास्त्रविषये विशेषतः तर्कसंग्रहम् अधिकृत्य चर्चां विदधातुं मम बालस्य अवसरः लब्धः इति आत्मानम् अत्यन्तं धन्यं मन्ये। भारतदेशे न्यायशास्त्रस्य या परंपरा सर्वत्र प्रवर्तते तत्र इदं प्राथम्येन तर्कसंग्रहग्रन्थं सर्वेपि पठन्ति। तस्य ग्रन्थस्य या निरूपणशैली अस्ति तत्रत्याः विभागाः प्रथमतः प्रत्यक्षखण्डः, अनुमानखण्डः, उपमानखण्डः, शब्दखण्डः एवम् अवशिष्टप्रकरणम् इति यः विभागः तेन प्रकारेण ततः परं बहुभिः दार्शनिकैः ग्रन्थरचनं कृतम्। ग्रन्थस्य निरूपणशैली बालानाम् अत्यन्तम् उपकारिणी। तदुक्तं ग्रन्थकर्त्रा तर्कसंग्रहकारेण अन्नंभट्टेन आदौ एव बालानां सुखबोधाय इति। एवञ्च नूनं भाष्यादि क्लिष्टग्रन्थान् बालाः न अधिगन्तुं प्रभवन्ति इति समालोच्य परमकारुणिकेन अन्नंभट्टेन अस्मादृशानां सुखबोधाय अयं ग्रन्थः रचितः। तत्र एतद्ग्रन्थस्य या उपपादनरीतिर्वर्तते सा सुगमा, परन्तु अनेन ग्रन्थेन तस्य ग्रन्थस्य पठनेन ये उत्कृष्टम् इतोपि अग्रिमं न्यायशास्त्रं पिपठिषन्ति तेषाम् उपकारः भवतु इति ग्रन्थकारस्य धीः आसीत्। तदनुसारेण मूलां पङ्क्तिं गृहीत्वा ये व्याख्यानकर्तारः व्याख्याकाराः एवं अध्यापकाश्च मूलां पङ्क्तिं विशदरूपेण उपपादयन्ति। तत्र मूलपङ्क्तेः उपपादनावसरे छात्राणां यथा सुगमबोधः भवेत् तादृशी काचन पद्धतिः अपेक्षिता इति सर्वत्र पण्डितानां विदुषाम् अभिप्रायः आसीच्च। दक्षिणदेशे विशेषतः आन्ध्रदेशे, तमिळ्नाडुप्रान्ते, कर्नाटकप्रान्ते न्यायशास्त्रस्य अध्यापनं प्रवर्तते। एवं महाराष्ट्रदेशेष्वपि तत्र तत्र न्यायशास्त्रम् अध्यापयन्ति। उत्तरदेशेपि काश्याम् एवं वङ्गप्रान्तेपि इदानीमपि उत्कृष्टतमं न्यायशास्त्रस्य अध्यापनं प्रवर्तते। एतासु सर्वासु पद्धतिषु तत्तत्प्रान्ते या न्यायशास्त्रस्य तर्कसंग्रहस्य अध्यापनरीतिर्वर्तते तत्र तासु पद्धतिषु मम भाग्यवशात् अहं काश्यां या अध्यापनस्य न्यायशास्त्रस्य अध्यापनस्य पद्धतिर्वर्तते तां लब्धवान्। एवं तयैव रीत्या मया स्वयं पठितम्। इदानीमपि अनेके छात्राः अनया रीत्या एव बोधिताः। अस्याः रीतेः अयं विशेषः वर्तते। वस्तुगत्या तर्कसंग्रहस्य उपपादनं कुर्वतः मम पद्धतिविशेषमादाय उपपादनस्य इदं बीजमस्ति। इयं पद्धतिः तर्कसंग्रहस्तु बालानां सुखबोधाय प्रवृत्तः इत्यत्र विवादः नास्ति, परन्तु तथापि तस्य सुगमस्यापि ग्रन्थस्य उपपादनावसरे बालाः यान् कष्टान् अनुभवन्ति तान् कष्टान् अपाकर्तुम् इयं पद्धतिः अत्यन्तम् उपकुर्यात् इति मम निश्चयः अस्ति। अतः तां पद्धतिम् अवलम्ब्य तर्कसंग्रहः उपपादनीयः इति मम अद्य अभिलाषा वर्तते। किञ्चित् तस्याः पद्धतेः विषये वक्तुमिच्छामि। इयं या रीतिः सा मम गुरुचरणाः गणेश्वरशास्त्री द्राविडपादाः ये इदानीं वाराणस्यां वर्तन्ते तैः
तेषां पितृचरणैः श्रीराजेश्वरशास्त्रिभिः पंडितराजैः एवं तेषां ये गुरुचरणाः वामाचरणभट्टाचार्याः ततः प्रभृति इयं परंपरा मन्निकटे आगता। तस्यां परंपरायां कः विशेषः अस्ति इत्युक्तौ सामान्यतः सर्वत्र देशे यद् अध्यापनं चलति तत्र गुरुः उपविशति, छात्राश्च तस्य पुरतः उपविश्य सः तान् बोधयति। तत्र एकं पुस्तकमादाय एकैकां पङ्क्तिं पठित्वा तद्रीत्या तस्याः पङ्क्तेः अर्थबोधः अध्यापकेन क्रियते। अस्यां पद्धतौ परं साक्षात् भाषणम् अकृत्वा काचन चित्रशैली एतैः अवलम्ब्यते। नाम एकं फलकं संस्थाप्य तदुपरि विवक्षितं विषयम् अध्यापकः चित्रयेत्। एकम् उदाहरणरूपेण वदामि। इदानीम् आधाराधेयभावः अग्रे अस्माभिः बोध्यः अस्ति। तत्र ते एकं चतुष्कोणं कुर्युः, तत्र आसनम् इति लिखेयुः। तदुपरि अपरमेकं त्रिकोणं वा चतुष्कोणं कृत्वा अयं यज्ञदत्तः इति अपरम् एकं चित्रं कुर्युः। इदानीम् अस्मिन् अयं यज्ञदत्तः इति यदा अध्यापकः बालं प्रति बोधयति तत्काले तस्य यत् केवलं बौद्धिकम् आलोचनं भवति तदुत्सृज्य सः किञ्चित् चक्षुषा अवलोकयितुं प्रभवति। तस्य या स्थितिर्वर्तते बालस्थितिः तस्याम् अवस्थायाम् इयं चित्रपद्धतिः तं महान्तम् उपकारं करोति। अनया रीत्या यः उपकारः भवेत्, कीदृश उपकारः भवेत्, एतत् बोधनस्य प्रबोधनस्य कीदृशलाभः भवेत् इति श्रोतारः अचिरादेव अवगच्छन्ति। तस्याः विषये मया न अधिकं वक्तव्यमस्ति, परन्तु इयं काशीस्था परमकारुणिकानां प्रातस्मरणीयानां पंडितराजानां राजेश्वरशास्त्रिणाम् इयम् अध्यापनपद्धतिः चित्रपद्धत्या तर्कसङ्ग्रहादि उपपादनं। तां पद्धतिम् अवलम्ब्य अन्नंभट्टेन रचितं तर्कसङ्ग्रहम् अहम् उपपादयितुम् इच्छामि। इदानीं सम्प्रदायरीत्या यत् न्यायशास्त्रं मया अवगतं तस्य निरूपणम् अहम् आरभे। इतः प्राक्तन ध्वनिमुद्रणानि मया अवलोकितानि, संस्कृतभारत्या यानि कृतानि तानि मया अवलोकितानि। तत्र के श्रमाः मया दृष्टाः इत्युक्तौ कदाचित् विदुषां भाषणं तत्र स्लिप ऑफ टंग इति उच्यते। तत्र भाषणे किञ्चित् स्खलनं भवति। तत्र यदा ध्वनिमुद्रणं यः करोति सः तत् यदि अ अ अ इत्यादि वर्णाः यदि क्रमेण भवन्ति कदाचित् विरुक्तिर्भवति, त्रिचतुर्वारम् एकस्यैव शब्दस्य यदि उच्चारणं करोति चेत् तर्हि ध्वनिमुद्रणकर्ता तान् दोषान् अपसारयितुं तम् अंशम् अपसारयति। तस्मात् एडिटिंग इति उच्यते। एवञ्च तस्मिन् अंशे अपसारिते पूर्वतनभागस्य एवं तदग्रे यः भागः वर्तते मध्ये एव आकस्मिकं चलनं दृश्यते। फिल्म किञ्चिदेवं चलति इति भाति। एवञ्च अयं यः दोषः वर्तते तद् ध्वनिमुद्रणस्य न दोषः, किन्तु एडिटिंग यदा क्रियते तद् अनिवार्यतया तद्भवति। तस्मात् एतत् चित्रणं यदा पश्यामः तत्र मध्ये छिन्नमिति बुद्धिर्न कर्तव्या, किन्तु एडिटिंग करणावसरे मध्ये यः अनावश्यकः भागः वर्तते, द्विरुक्त्यादिकं यद् वर्तते तद् अपसारयितुम् अस्माकं ये मुद्रणकर्तारः वर्तन्ते तैः कृतः अयम् आयासः इति एकः विषयः अवश्यं भवद्भिः ज्ञातव्यः। अग्रे अत्र एनं फलकं गृहीत्वा अहं किञ्चित् लिखामि। तत्र फलके त्वराविशेषेण लिखनावसरे किञ्चित् मात्रादि लिखने श्रमः भवति। तत्काले वयं न गृहीतुं प्रभवामः, कालान्तरेण गृह्णीमः। कालान्तरेण यदा तद् चित्रणं दृश्यते तदा अरे इयं मात्रा अत्र मया न लिखिता इति अहम् अवगच्छामि। परन्तु तत्काले तां मात्रां वयं शोधयितुं न प्रभवामः। तर्हि तत्र पुनः सर्वस्यापि मुद्रणम् अस्माभिः
कर्तुं न शक्यते, तत्र महान् आयासः वर्तते, तेषामपि श्रमः अस्ति, अस्माकमपि श्रमः भवति। कदाचित् घण्टाद्वयं घण्टात्रयमपि एकमेव चित्रं संस्थाप्य तत्र चित्रणं चलति। तस्मात् तत्र मात्रा या लुप्ता अस्ति अथवा दीर्घं ह्रस्वं किमपि अन्यथा भवति चेत् पुनः तत्र शोधनं न कर्तुं शक्यते। अतः यावत्पर्यन्तं तद् अशुद्धपत्रम् एवं वक्ता च अत्र स्क्रीन् मध्ये दृश्यते तावत्पर्यन्तम् एका पट्टिका अधः चलेत्, तत्र शोधितं भवति उपरि यद् लिखितमस्ति तद् एवं पठनीयं। यदि एवं लिखितं स्यात्, किमपि तत्र गौः इति वर्तते इति मन्यतां, तत्र गौः इत्यत्र मात्राद्वयम् अपेक्षते, तत् यदि एका एव मात्रा यदि अत्र लिखिता स्यात् तत्र मात्राद्वयं पठनीयम् इति अधः लिखितं भवेत्। एवञ्च एवं रीत्या यत् शोधयितुं न शक्यते, यद् लिखितमस्ति यत् शोधयितुं न शक्यते तत् अत्र पट्टिकां संस्थाप्य ध्वनिचित्रणकारः अत्र शोधनं कुर्युः इति द्वितीयः विषयः। तत्र भाषणावसरे तत्र उत्साहविशेषवशात् यदा भाषणं क्रियते तत्काले कदाचित् द्विरुक्तिर्भवति, किञ्चित् अन्यथा पदं निर्गच्छति, अपशब्दः निर्गच्छति, तत्काले तत् अयम् अपशब्दः इति अस्माभिर्ज्ञायते, परन्तु कालान्तरेण तस्य शोधनं कर्तुं न प्रभवामः। अतः विद्वद्भिः कदाचित् मम मुखात् अग्रिमे व्याख्याने अपशब्दः निर्गच्छति चेत्, तर्हि दुर्वाक्यं यदि निर्गच्छति चेत् तस्मिन् विषयेपि अहं क्षन्तव्यः। यदि कश्चित् अपपदार्थः प्रमेयदोषः, यदि यदहं अग्रे शास्त्रं तर्कशास्त्रं तर्कसङ्ग्रहं निरूपयामि, तस्मिन् निरूपणे कश्चित् यदि अपदार्थः अशास्त्रीयः पदार्थः मया निरूप्यते चेत् तर्हि सः अपि विषयः पण्डितैः मन्निकटे निवेदनीयः। इतः परं वयं कथम् एतस्य शास्त्रस्य उपक्रमः तं विषयं चिन्तयामः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। तत्र अन्नंभट्टेन आदौ मङ्गलाचरणं कृतं, निधाय हृदि विश्वेशं, विश्वेशं जगन्नियन्तारम् ईश्वरं हृदि निधाय तस्य नितरां ध्यानं कृत्वा विधाय गुरुवन्दनं स्वगुरुं विद्यागुरुं प्रणम्य बालानां सुखबोधाय, ये बालाः पदार्थान् ज्ञातुम् इच्छन्ति तेषां सुखबोधाय, तेषाम् अनायासेन बोधः भवतु इति तदर्थं तर्कसङ्ग्रहः क्रियते तर्कसङ्ग्रहः। अत्र यदा ग्रन्थं कर्तुं कश्चित् प्रवर्तते तत्र सम्भावितानां विघ्नानाम् उपशमाय, तेषां नाशाय सर्वेपि ग्रन्थकाराः मङ्गलाचरणं कुर्वन्ति। अनेन मङ्गलाचरणेन विघ्ननाशः भवति, विघ्नानाम् उपशमः भवति, ग्रन्थस्य समाप्तिर्भवति, निर्विघ्नतया परिसमाप्तिर्भवति इति साम्प्रदायिकानां निश्चयः। तदनुसारेण सर्वेपि मङ्गलाचरणं कुर्वन्ति। अनेनापि ग्रन्थकारेण निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः इति मङ्गलाचरणं कृतं। तत्र कश्चित् यदि ग्रन्थम् आरचयति, ग्रन्थं लिखितुम् उपक्रमते, तत्काले ये बुद्धिमन्तः वर्तन्ते, ये प्रेक्षावन्तः वर्तन्ते, तेषां प्रवृत्तये अनेन ग्रन्थेन किं निरूप्यते, अयं ग्रन्थः केन पठनीयः, अस्य फलं किम् इति अवश्यं वक्तव्यं भवति। अस्य विषयः न ज्ञायते चेत् अस्य ग्रन्थस्य पठनेन मम किं फलं भवेत्
इति यदि बुद्धिमान् न जानाति तर्हि बुद्धिमतः ग्रन्थपठने प्रवृत्तिर्न भवति। अतः प्रथमतः एव ग्रन्थकारेण द्वितीयभागे श्लोकस्य द्वितीयभागे एतत् चतुष्टयमपि उक्तं। सम्बन्धः, प्रथमतः विषयः, प्रयोजनम्, अधिकारी एवं सम्बन्धः। अस्य ग्रन्थस्य विषयः कः इत्युक्तौ तर्कसङ्ग्रहः। तर्काः तर्क्यन्ते इति तर्काः, तर्क्यन्ते प्रतिपाद्यन्ते इति तर्काः, ये निरूपयितुं शक्यन्ते, ये निरूप्याः भवन्ति। के ते? सर्वेपि पदार्थाः वक्ष्यमाणाः द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः इति वक्ष्यमाणाः तर्काः एते अस्य ग्रन्थस्य निरूप्याः, बोधयितुम् इष्टाः, एतेषां प्रतिपादनेन मया क्रियते इति, एतेषां प्रतिपादनं मया क्रियते इति ग्रन्थकारः वदति। एवञ्च प्रथमतः विषयः निरूपितः। तर्हि अधिकारी कः? अस्य शास्त्रस्य, अस्य ग्रन्थस्य अधिकारी कः इत्युक्तौ बालानाम्। एवञ्च यः बालः भाष्यादिप्रौढग्रन्थान् पठितुं न प्रभवति, सद्यः शास्त्रमार्गे प्रविशति, तादृशः यः बालः सः अस्य ग्रन्थस्य अधिकारी इति अधिकारिनिरूपणमपि कृतं। प्रयोजनं किं? फलं किं? ग्रन्थस्य सुखबोधाय। एवञ्च सुखेन बोधः, अनायासेन तेषां कोमलधियां बालानां क्लेशः मा भूत्, अनायासेन निरूप्यस्य विषयस्य ज्ञानं भवेत् इति एतदर्थम् अयं ग्रन्थः रचितः। तर्हि अस्य ग्रन्थस्य प्रयोजनं किं? पदार्थानाम् अनायासेन बोधः, पदार्थविषयकं ज्ञानम् अस्य ग्रन्थस्य प्रयोजनं। सम्बन्धस्तु सर्वत्र एकविध एव भवति, निरूप्यनिरूपकभावः। इत्युक्तौ ग्रन्थः पदार्थानां निरूपणं करोति, बोधनं करोति। एवं विषयाः निरूप्याः भवन्ति। यथा अस्माभिः अग्रे पदार्थनिरूपणावसरे सर्वत्र निरूप्यनिरूपकभावः दृश्यते, आलोच्यते। तत्र व्यासमहर्षिं वयम् उदाहरामः। व्यासमहर्षिः किं करोति? कृष्णलीलां बोधयति, कृष्णलीलां निरूपयति। तस्मात् कृष्णलीलाः व्यासमहर्षिणा बोध्यन्ते, कृष्णलीलाः निरूप्याः भवन्ति। व्यासस्तु लीलानां निरूपकः। तद्वदेव अयं ग्रन्थः एतेषां सप्तपदार्थानां निरूपकः, सप्तपदार्थाः निरूप्याः। तत्र विशेषतः चित्रादिनिर्माणेन अमुं विशदम् इतोपि अवसरे उपपादयामि। एवञ्च अनेन उत्तरार्धेन, श्लोकस्य उत्तरार्धेन ग्रन्थकृता विषयः, अधिकारी, प्रयोजनम् एवं सम्बन्धः, एतच्चतुष्टयमपि अन्नंभट्टेन विदुषा निरूपितं। तद् अग्रिमपङ्क्तिः तर्कसङ्ग्रहे वर्तते। द्रव्यगुणकर्मसामान्यविशेषसमवायाभावः सप्तपदार्थाः। तत्र भाष्यादिग्रन्थेषु इदमुच्यते, त्रेधा हि अस्य शास्त्रस्य गतिः। इदं शास्त्रं कथं प्रवर्तते? त्रेधा प्रवर्तते, त्रिप्रकारेण प्रवर्तते। तत्र उद्देशः, लक्षणं, परीक्षा च इति। तत्र उद्देशः नाम नाम्ना वस्तुसङ्कीर्तनम्। इत्युक्तौ अग्रे ये निरूप्याः पदार्थाः तेषां नामसङ्कीर्तनमेव क्रियते। तस्य वक्ष्यमाणं लक्षणम् उद्देशग्रन्थे नान्तर्भवति। केवलम् इदानीं द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः इत्यनेन किं कृतं? ते यद् निरूप्यमस्ति अग्रे तेषां संज्ञामात्रं गृहीतं, न तु विशदं निरूपणं कृतम्। एवञ्च संज्ञामात्रग्रहणेन यन्निरूपणं तस्य भागस्य, ग्रन्थभागस्य उद्देशग्रन्थः इति शास्त्रे प्रसिद्धिर्वर्तते। द्वितीयभागः यः प्रवर्तते तस्य लक्षणभागः इति उच्यते।
उद्देशः लक्षणं द्वितीयं लक्षणं तत्र एकं पदार्थं यदा वयं ज्ञातुं इच्छामः तत्काले तं पदार्थं यः मनुष्यः जानाति सः सामान्यतः तस्य पदार्थस्य विशेषान् वदति। एकम् उदाहरणरूपेण यदि वयं स्वीकुर्मः तर्हि कश्चित् मन्निकटे पृच्छति तत्र सङ्गणकपदार्थः कः इति कश्चित् मन्निकटे पृष्टवान्। तदा यः अस्य ज्ञाता सङ्गणको नाम कः इति यः जानाति सः तस्य पदार्थस्य ये विशेषाः एवं तस्य एकः फलकः भवति तस्य पुरतः कीबोर्ड् भवति एवं एका सञ्चिका भवति तत्र सर्वं स्थापितं भवति इति सर्वं निरूपयति। तस्य ये विशेषाः तान् अर्थान् यदा ज्ञाता निरूपयति इदं यद् निरूपणं तत् कथं भवति तस्य वक्तुः इत्युक्तौ एतन् निरूपणेन सः सङ्गणकं सम्यक् जानीयात् एवञ्च सः यद्यद् वदति तत् सर्वेषु सङ्गणकेषु भवति एवं सङ्गणकातिरिक्ते न भवेत्। सर्वेषु सङ्गणकेषु उक्ताः पदार्थाः भवेयुः एवं अन्यत्र पदार्थे ते धर्माः न भवेयुः ते पदार्थाः न भवेयुः इदम् उच्यते लक्षणं। तस्मिन् पदार्थे विद्यमानः असाधारणधर्मः असाधारणो नाम यः अन्यत्र न भवति। इतोपि एकम् उदाहरणं पश्यामः। शास्त्रे सर्वदा इदम् उदाह्रियते गोः लक्षणं किम् इति पृच्छति कश्चित्। किं पृच्छति? गोः लक्षणं किं? तदा कश्चित् वदति शृङ्गं गोः लक्षणं। किं स्वीकुर्मः वयं शृङ्गं गोः लक्षणमिति? कुतः? शृङ्गं महिष्यामपि भवति हरिणेपि भवति तस्मात् शृङ्गं गोः न लक्षणम्। एवं भवतु तर्हि शृङ्गं मा भूत् कृष्णवर्णः गोः लक्षणमिति कश्चित् ब्रवीति। तदा झटिति बालः वदति मद्गृहे तु श्वेता गौरपि अस्ति अतः कृष्णरूपं गोः लक्षणं न भवितुमर्हति। तर्हि किं वक्तव्यं? यत् केवलं गवि एव भवति सर्वासु गोषु यद्भवति तत् गोर्लक्षणं। यथा सास्ना अत्र यः कोमलभागः भवति ग्रीवायाः अधस्तात् एवं ककुत् अत्र यः उच्चभागः भवति तस्याः ग्रीवायाः उपरितने भागे सः ककुत् इति उच्यते। एवञ्च सास्नादिमत्वम् एवं ककुद्मत्वं च गोः लक्षणम् इति वदामः। तथा च ककुद्मती एवं सास्नावती गौः एवञ्च सास्नादिमत्वं गोर्लक्षणम् इति उच्यते। अनेन निरूपणेन किं भवति? परः गां लक्षणेन प्रतिपद्यते। इदं लक्षणं यस्मिन् पदार्थे वर्तते सः पदार्थः गौः इति सा जानाति। एवञ्च लक्षणनिरूपणेन श्रोतुः पदार्थज्ञानं भवति। इतोपि अपरः एकः भागः भवति। इदं जातम् उद्देशः लक्षणम् इति भागद्वयं जातम्। तृतीयः भागः भवति परीक्षा इति। आदौ भाष्यकृद्वचनं मया उक्तम् उद्देशः लक्षणं परीक्षा च इति त्रेधा शास्त्रस्य गतिः। तत्र तृतीयप्रकारः यः वर्तते तस्य कथमस्ति? यद् लक्षणम् उक्तं तत् सर्वासु गोषु वर्तते न वा? इदं लक्षणं सम्यक् वर्तते न वा? अनेन श्रोतुः सम्यक् ज्ञानं भवेन्न वा? कुत्रचित् अन्यत्रापि इदं वर्तते वा इति सर्वमपि यत् परीक्षणं लक्षणस्य परीक्षणं यद्वर्तते अस्यैव परीक्षाभागः इति शास्त्रे प्रसिद्धिर्वर्तते। अस्मिन् ग्रन्थे परीक्षाभागस्तु न वर्तते। तर्कसङ्ग्रहग्रन्थे केवलम् उद्देश्यभागः एवं लक्षणभागः एतद् भागद्वयमेव वर्तते। परीक्षा तु तर्कसङ्ग्रहग्रन्थे नास्ति। एवञ्च आदिमभागद्वयम् अनुसृत्य
प्रथमतः अन्नंभट्टः वक्ष्यमाणानां सर्वेषां पदार्थानां संज्ञाः उल्लिखति। प्रथमतः सप्तपदार्थानां संज्ञाः उक्ताः। द्रव्य गुण कर्म सामान्य विशेष समवायाभावाः सप्तपदार्थाः। तत्र मया सर्वदा पाठनावसरे इदम् उदाहरणमुच्यते। रामलक्ष्मणभरतशत्रुघ्नाः दशरथस्य पुत्राः इति कश्चित् वदति। तत्काले किं दशरथस्य चत्वारः पुत्राः वा पञ्च अथवा त्रयः इति सन्देहः श्रोतुः भवति वा? न भवति। यथा रामलक्ष्मणभरतशत्रुघ्नाः इति विभागः कृतः तेनैव दशरथस्य चत्वारः पुत्राः इति ज्ञायते। तथापि पुनः चत्वारः इति कथनस्य अपेक्षा न भवति। लोके तथा व्यवहारः न दृश्यते। अन्नंभट्टेन परं द्रव्यगुणकर्म सामान्यविशेषसमवायाभावाः इति विभागं कृत्वा पुनः सप्तपदार्थाः इति सप्त इति संज्ञा तत्र उल्लिखिता। तस्य किं प्रयोजनम् इति विचारे शास्त्रकाराः वदन्ति अस्ति अस्याः प्रयोजनं। लोके कदाचित् तादृशभाषणस्य प्रयोजनं न स्यात्, परन्तु स्वस्य पदार्थान् परिगणयितुं प्रवृत्तः ग्रन्थकारः यदा स्वाभिमतम् अर्थं वदति तत्काले ये प्रतिवादिनः वर्तन्ते अन्यदार्शनिकाः तेषां मतं निवारयितुमपि इच्छति। तत्र दर्शनान्तरे केचन शक्तिः अतिरिक्तः पदार्थः इति मन्यन्ते, सादृश्यम् अतिरिक्तः पदार्थः इति मन्यन्ते। तेषां मतं निवारयितुं सप्तैव पदार्थाः वर्तन्ते। ये अन्यदार्शनिकैः उच्यन्ते पदार्थाः तेषाम् एतेषु सप्तसु एव अन्तर्भावः निक्षेपः योजनं कर्तुं शक्यते इति। तद् अतिरिक्तपदार्थाः न सन्ति। केचन वदन्ति अभावः इति पदार्थः एव नास्ति, तेषां मतमपि अनेन निवारणीयमस्ति। अतः न्यूनाः अपि पदार्थाः न सन्ति, अधिकपदार्थाः अपि न सन्ति इति एतत् स्वमतं व्यवस्थापयितुम् अन्नंभट्टेन सप्तग्रहणम् आदौ कृतम्। यद्यपि अत्र ग्रन्थे लक्षणविभागः तत्र गन्धवती पृथ्वी इत्यादि विभागेन आरभ्यते, परन्तु संप्रदायरीत्या यदा द्रव्यगुणकर्म सामान्यविशेषसमवायाभावाः सप्तपदार्थाः इति विभागवाक्यम् उच्चारयामः तदैव छात्राणां किञ्चित् ग्रहणे सौकर्यं भवतु इति धिया बीजप्रक्षेपः किञ्चित् तस्य लक्षणं क्रियते। सौकर्याय, बोधनसौकर्याय किञ्चित् लक्षणमुच्यते। तदनुसारेण तत्र उच्यते द्रव्यलक्षणं। प्रथमतः सप्तसु पदार्थेषु द्रव्यं, गुणः, कर्म, सामान्यं, विशेषाः, समवायः, अभावः इति ये सप्तपदार्थाः तेषु द्रव्यम् इति प्रथमतः स्थापितम्। तर्कसंग्रहकारेण विशिष्य द्रव्यलक्षणं गुणलक्षणं तर्कसंग्रहग्रन्थे न कृतमस्ति। अतः संप्रदाये एतल्लक्षणं क्रियते। एवं सप्तसु पदार्थेषु सत्सु प्रथमतः द्रव्यमेव कुतः गृहीतम् इति अपि किञ्चित् बालानां बोधनाय चिन्त्यते। तत्र प्रथमतः किं लक्षणं द्रव्यस्य इत्युक्तौ गुणः द्रव्यस्य लक्षणं। कोऽर्थः? यानि वक्ष्यमाणानि नवद्रव्याणि वर्तन्ते तेषु कश्चित् गुणः अवश्यं भवति। पृथिव्यां गन्धः वर्तते, जले शीतस्पर्शः वर्तते, तेजसि उष्णस्पर्शः, वायौ
स्पर्शः वर्तते, आकाशे शब्दः वर्तते, काले एवं दिशि च संयोगादि पंचगुणाः वर्तन्ते, आत्मनि ज्ञानादिगुणाः वर्तन्ते, मनसि अपि संयोगादिगुणाः वर्तन्ते। एवञ्च सर्वेषु नवद्रव्येषु कश्चित् गुणः अवश्यं भवति। एवं अयं गुणपदार्थः केवलं द्रव्ये एव तिष्ठति। कोऽर्थः? द्रव्यातिरिक्ते कुत्रापि गुणे, कर्मणि, सामान्ये, विशेषे, समवाये, अभावे न तिष्ठति। एवञ्च अयं गुणपदार्थः सर्वेषु एक एव गुणः सर्वत्र तिष्ठेदिति न निर्भरः, परन्तु गुणः कश्चित् द्रव्ये भवति, सर्वेषु द्रव्येषु तिष्ठति। एवं द्रव्यातिरिक्ते गुणादौ क्वापि न तिष्ठति। अतः द्रव्यस्य गुणः लक्षणम् इति लक्षणमुच्यते। अन्यः एकः विषयः ज्ञातव्यः। अनेके पदार्थाः वर्तन्ते, प्रथमतः द्रव्यनिरूपणमेव कुतः कृतम् इति जिज्ञासा भवति। तत्र सम्प्रदाये उच्यते इदं द्रव्यम् अन्येषां षण्णामपि पदार्थानाम् आश्रयः। द्रव्यमाश्रित्य गुणादयः पदार्थाः तिष्ठन्ति। पश्यन्तु, उदाहरणरूपेण पश्यामः। एकं घटं स्वीकुर्वन्तु, तस्मिन् घटे रूपं नीलरूपं दृश्यते, सः चलति, एवञ्च तत्र क्रिया वर्तते, कर्म वर्तते। वक्ष्यमाणं घटत्वरूप सामान्यं जातिः सर्वेषु घटेषु घटत्वं तिष्ठति इति अग्रे साधयामः। एवञ्च तत्र घटे सामान्यमपि वर्तते। तत्र द्रव्यान्तर्गतः परमाणवः, आकाशः, कालः, दिक्, आत्मा एवं मनः, एतेषु नित्यपदार्थेषु विशेषाः अपि वर्तन्ते, तान् अपि अग्रे साधयामः। समवायः, सम्बन्धः, सोऽपि द्रव्यम् आश्रित्य तिष्ठति, अन्यत्र अयं न तिष्ठति इति नोच्यते, द्रव्यमाश्रित्य अवश्यं तिष्ठति। एवम् अभावोऽपि नास्तीति प्रत्ययवेद्यः, प्रत्ययो नाम ज्ञानं, नास्तीति ज्ञानेन सिद्धः पदार्थः अभावः अयमपि द्रव्ये तिष्ठति। अन्यत्रापि तिष्ठेत्, परन्तु सर्वेपि पदार्थाः, षडपि पदार्थाः अवश्यं द्रव्यमाश्रित्य तिष्ठन्ति। तस्मात् सर्वेषाम् आश्रयभूतम् इदं द्रव्यमिति ग्रन्थकारैः अस्य द्रव्यस्य प्रथमतः निरूपणं क्रियते। तदनुरोधेन द्रव्यगुणकर्मसामान्य इत्यादि पङ्क्तौ प्रथमतः अन्नंभट्टेन द्रव्यनिरूपणं कृतम्। द्वितीयः अस्ति गुणः। अस्य यल्लक्षणं वर्तते तत् यदा विशेषतः गुणनिरूपणम् आरभ्येत तत्काले अहं वक्ष्यामि, एतस्य बोधने ईषत् पूर्वतनपदार्थानाम् अवबोधः अपेक्षितः अस्ति। तस्मात् गुणलक्षणम् एवं कर्मलक्षणम् अहं तत्तत्पदार्थानां निरूपणावसरे विशिष्य वदामि। इदानीं सामान्यं निरूपयितुम् इच्छामि। अस्यापि निष्कृष्टं लक्षणं ग्रन्थकारेण स्वयं यदा उच्यते तदैव विशेषतः समन्वयादिकं चिन्तयामः, परन्तु सम्प्रदाये या सामान्यसाधनस्य रीतिर्वर्तते तां रीतिमनुसृत्य अद्य वयं चिन्तयामः। एकम् उदाहरणं पश्यन्तु। कश्चित् बालः स्वमात्रा सह स्वगृहस्य गवाक्षे स्थितः। तत्र गवाक्षात् यदा बहिः पश्यति तत्र काञ्चित् गां सः अवलोकयति। सः न जानाति इयं गौरिति। किं भवति? माता तं बोधयति, चैत्र इयं गौः इति अवबोधयति। पश्यन्तु भवन्तः, अयं बालः मात्रा उच्चारितेन वाक्येन इयं गौः इति जानाति।
सम्यक् अस्ति। इतः परं सायङ्काले सैव बालः स्वपित्रा सह उद्यानं प्रति याति। मध्ये मार्गं तस्य पिता एकां गां दृष्ट्वा बालं प्रति बोधयति, पश्य पश्य इति। तदा झटिति बालः वदति इयं गौः इति। अत्र भवद्भिः आलोचनीयं, किं प्रातःकाले गवाक्षाद् या गौः बालेन दृष्टा सैव इदानीं मार्गे दृष्टा वा न दृष्टा। सा तु श्वेतगौः आसीत्, इयं तु कृष्णा गौः। एवञ्च वर्णस्तु भिन्नः। तस्याः ये पादाद्यवयवाः वर्तन्ते, शृङ्गादिकं वर्तते, तदन्यत्। अस्याः ये अवयवाः मुखादिकं शृङ्गादिकं पादादिकं तत्सर्वं भिन्नम्। एवञ्च तस्याः पादादिकं सर्वं भिन्नं। गवाक्षात् दृष्टा या गौः तस्यापि अवयवाः सर्वेपि भिन्नाः। तथापि पूर्वम् अदृष्टामपि ताम् अभिनवां गां दृष्ट्वा श्वेतवर्णात्मिकाम् अयं बालः झटिति उक्तवान् इयं गौः। पितुः उपदेशं न अपेक्षते। प्रातःकाले सकृदेव मात्रा बोधितः। तर्हि कथम् अयं बालः तम् अभिनवं पदार्थं गां ज्ञातवान्? तत्र शास्त्रकारैः उच्यते, तस्य कारणं भवति सामान्यं। पश्यन्तु, यदा गवाक्षात् सः बालः बहिः पश्यति तत्काले सः न केवलं तादृश अवयवादिविशिष्टां गां पश्यति, पादमुखादियुक्तां गां पश्यति, किन्तु तस्यां गवि सः किं पश्यति? अतिरिक्तं पदार्थं गोत्वं। गोत्वम् इति अतिरिक्तं पदार्थं पश्यति। एवञ्च तादृशगोत्वरूपं पदार्थम् अभिनवगविप दृष्ट्वा, या इदानीं गौः तेन दृष्टा, तस्यां गवि अपि सः तदेव गोत्वम् अवलोकयति। एवञ्च यो यः गोत्वविशिष्टः सः सर्वोऽपि पदार्थः गौः इति सः प्रथमपर्याये एव जानाति। प्रथमं यद् ज्ञानं तस्य उत्पद्यते तदेव जानाति। एवञ्च अभिनवं याङ्काञ्चन गान् दृष्ट्वा इयं गौः इति सः जानाति। यदि गोत्वं यदि नाङ्गीक्रियते, इदं सामान्यम् अनेकेषु समानेषु विद्यमानः धर्मः, समानानां भावः सामान्यं यदि नाङ्गीक्रियते, तर्हि अभिनवस्य अपूर्वस्य पूर्वम् अदृष्टस्य पदार्थस्य अस्माकं ज्ञानं न स्यात्। अनुभूयते अस्माभिः, सर्वैरपि अस्माभिः अपूर्वं पदार्थं दृष्ट्वापि यः पदार्थः एतत् प्राग् न दृष्टः, केवलं तत् सजातीयः पूर्वं दृष्टः, परन्तु तत्र विद्यमानं धर्मं नूतनपदार्थेष्वपि दृष्ट्वा अयं सः, अयं गौः, इयं गौः, अयं घटः इति विद्मः। कुतः? सर्वेषु घटेषु वयं घटत्वं जानीमः, सर्वेषु पटेषु पटत्वं जानीमः, सर्वासु मालासु मालात्वं जानीमः, सर्वेषु मनस्सु मनस्त्वं जानीमः, सर्वेषु आत्मसु आत्मत्वं जानीमः। एवञ्च इदं सामान्यं ये सजाति एकविधाः तुल्याः समानाः तुल्य अवयवैः जायमानाः पदार्थाः, इदं द्रव्यविषये बोध्यते, सर्वत्र अवयवाः भवन्त्येव इति निर्बन्धः नास्ति। परन्तु इदानीं बालबोधाय इदं वदामः, तुल्येषु पदार्थेषु विद्यमानम् अनेकेषु विद्यमानम् एकम् अनुगतम्, अनुगतम् इत्युक्तौ सर्वत्र विद्यमानम् एकं नित्यम्, इदमेव सामान्यम्, अस्य एव जातिः इति संज्ञा भवति। तत्र
सामान्यस्य विषये इदानीं चिन्तितमस्माभिः अग्रिमपदार्थः वर्तते विशेषः। तं विशेषमधिकृत्य कथम् उपपाद्यते तदिदानीं दर्शयामि। एकमिदानीम् इदं कर्गजं स्वीकुर्मः, अमुं कर्गजं स्वीकुर्मः। अयमेकः अखण्डः पदार्थः अस्ति, अनेकैः अवयवैः अयम् उत्पादितः अस्ति। इदानीं पश्यन्तु, एवं कल्पयामः, अस्य इमौ द्वौ अवयवौ, अयमेकः अवयवः, अयमेकः अवयवः, इदं गृहीतम्। इतः परं किं क्रियते इत्युक्तौ तयोर्मध्ये एकम् अवयवं गृहीत्वा तस्य पुनः खण्डनं क्रियते। इतः परं पश्यन्तु, अयमेकः अखण्डः अवयवी आसीत्, अयं द्वाभ्याम् अवयवाभ्याम् उत्पन्नः, अयमेकः अवयवी अस्ति, अयमपि एताभ्यां द्वाभ्याम् अवयवाभ्याम् उत्पन्नः। इदानीम् अयम् अवयवी एवं पूर्वं यः अयम् अवयवी, अयम् अनयोर्मध्ये परस्परं भेदः अस्ति इति वयं स्वीकर्तुं प्रभवामः। कुतः? अयं यः अवयवी सः एताभ्यां द्वाभ्याम् अवयवाभ्याम् उत्पन्नः। एवम् अयं यः अवयवी आसीत्, अयं कुतः एतस्माद् अवयविनः भिन्नः? अयम् एताभ्यां द्वाभ्याम् अवयवाभ्याम् उत्पन्नः। एवञ्च यस्य अवयवः वर्तते तस्य अन्यस्मात् पदार्थात् भेदः कथम् अस्माभिः साध्यते इत्युक्तौ अवयवानां परस्परभेदात्। अयम् अवयवी एतस्माद् अवयविनः भिन्नः। कुतः? परस्परम् अवयवयोर्भेदात्। इदानीम् अन्यम् एकम् अवयवं स्वीकुर्मः, अस्यापि छेदनं कृतम्। इदानीम् अयम् एतस्माद् अवयविनः भिद्यते न वा? भिद्यते। कुतः? अस्यापि अवयवौ भिन्नौ। इदानीम् इतोपि एकम् अवयवम् एवं छित्त्वा स्वीकुर्मः, अनयोः परस्परं भेदः वर्तते न वा? अस्ति। कुतः? एतस्य अवयवः भिन्नः, अस्य अवयवः भिन्नः। पुनः एकम् अवयविनं स्वीकुर्मः, अस्य छेदनं क्रियते चेत् इदानीं यौ द्वौ अवयवौ निष्पन्नौ, अनयोः परस्परं भेदः कथं सिद्ध्यति इत्युक्तौ अस्य अवयवौ भिन्नौ, अस्य अवयवौ भिन्नौ। एवं रीत्या यदि छेदनं कुर्मः, क्रमेण यच्छेदनं प्रवर्तते तत्काले यं चरमम् अवयवं वयं लभामहे, एवं स्वीकुर्वन्तु, अयं चरम अवयवः, इतोपि अनयोः छेदनं न भवति, एवं मन्यताम्। इतोपि अनयोः छेदनं न भवति। इदानीम् एतयोः परस्परं भेदः कथं सिद्ध्येत्? इदानीं चिन्तनस्य विचारः कः? विषयः कः? अनयोः चरम अवयवयोः परस्परं भेदसाधनाय पूर्वं यः उपायः अस्माभिरादृतः, अस्य अवयवः अस्य अवयवश्च भिन्नः, अयम् अन्याभ्याम् अवयवाभ्याम् उत्पन्नः, अयम् अन्याभ्याम् अवयवाभ्याम् उत्पन्नः इति वक्तुं न शक्यते। कुतः? अनयोः पुनः छेदनं न कर्तुं शक्नुमः, अनयोः अवयवौ न स्तः। तर्हि इदानीं परस्परं यौ अन्त्यावयवौ, अस्य संज्ञापि शास्त्रे प्रसिद्धा, यस्य छेदनं न भवति तादृशः यः चरमावयवः अयमेव शास्त्रे परमाणुः इति प्रसिद्धः। इदानीं चिन्त्यताम्, अयं यः परमाणुः, अस्य का संज्ञा जाता? अयं परमाणुः इति व्यवह्रियते। अयमपि एकः परमाणुः इति व्यवह्रियते। इदानीं चिन्तनीयम्, अनयोः परमाणवोः परस्परं भेदः, अयं परमाणुः अन्यः, अयं परमाणुः अन्यः इति अस्माभिः कथं ज्ञातुं शक्येत? तदर्थं कणादमहर्षिणा एकः पदार्थः कल्पितः। अस्य पदार्थस्य विशेषः इति संज्ञा। अस्य पदार्थस्य विशेषः इति संज्ञा। किं क्रियते अनेन विशेषेण? अयं कुत्रचित् तिष्ठति,
इत्युक्तौ एकैकस्मिन् परमाणौ एकैकः विशेषः तिष्ठति। अयम् एकः विशेषः अस्ति, एतस्मिन् एकः विशेषः वर्तते, अयम् एकः परमाणुः, एतस्मिन् एकः विशेषः वर्तते। एवं जगतीतले यावन्तः परमाणवः वर्तन्ते, परमाणुर्नाम इदानीमेव उक्तः द्रव्यस्य खण्डनेन यः अन्त्यः अवयवः निष्पद्यते ततोपि तस्य छेदनं न भवति, अन्त्यः अवयवः लभ्यते, निष्पद्यते इत्युक्तौ उत्पद्यते इति नार्थः, अन्त्यः अवयवः लभ्यते, सः परमाणुः। तस्मिन् परमाणौ एकः विशेषसंज्ञकः पदार्थः कणादमहर्षिणा उक्तः। किम् अनेन विशेषेण क्रियते? सर्वेषां परमाणूनां परस्परं भेदः साध्यते। कथं वयं विद्मः अयं परमाणुः एतस्मात् परमाणोः भिन्नः विशेषात्, अस्मिन् अन्यः कश्चित् विशेषः वर्तते, अस्मिन् परमाणौ अन्यः कश्चित् विशेषः वर्तते। एवञ्च अनेन विशेषेण अयं परमाणुः सर्वेभ्यः परमाणुभ्यः भिन्नः इति बोध्यते। एतस्मिन् परमाणौ यः विशेषः वर्तते तेन विशेषेण अयं परमाणुः जगतीतले यावन्तः परमाणवः वर्तन्ते तेभ्यः भिन्नः इति अस्माकं बोधः जायते। एवञ्च अयमेव विशेषः इति उच्यते। एतदादायैव अमुं विशेषमादायैव अस्य शास्त्रस्य यद् कणादमहर्षिणा प्रोक्तं शास्त्रं वैशेषिकशास्त्रमिति तस्य वैशेषिक इति संज्ञापि जाता। अनेन शास्त्रेण विशेषसंज्ञकः कश्चित् पदार्थः स्थापितः, तस्मात् अस्य शास्त्रस्य वैशेषिकशास्त्रम् इति प्रसिद्धिर्जाता, विशेषस्य शास्त्रम्। एवञ्च अत्रापि सिद्धान्तानां विषये तदा तदा मया पाठेषु चर्चा क्रियते। अयं वैशेषिकाणां प्रतितन्त्रसिद्धान्तः। प्रतितन्त्रसिद्धान्तो नाम यः एकेनैव शास्त्रेण अङ्गीक्रियते, अन्ये शास्त्रकाराः यं पदार्थं यं सिद्धान्तं यं निर्णयं नाङ्गीकुर्वन्ति सः तस्य शास्त्रस्य प्रतितन्त्रसिद्धान्तः इति उच्यते। यथा पश्यन्तु, वेदान्तिनः जगन्मिथ्या ब्रह्म एकमेवाद्वितीयम् इति आहुः। अन्ये ये पञ्च दार्शनिकाः, आस्तिकदार्शनिकाः, नास्तिकाः वा वर्तन्ते ते एकमेवाद्वितीयं ब्रह्म इति नाङ्गीकुर्वन्ति। एवं जगतः मिथ्यात्वमपि नाङ्गीकुर्वन्ति, जगत् सत्यम् इति पञ्चदार्शनिकाः वदन्ति। वेदान्तिनः किं वदन्ति? जगन्मिथ्या। एवञ्च जगन्मिथ्या इति यथा वेदान्तिनां प्रतितन्त्रसिद्धान्तः एकस्मिन्नेव शास्त्रे स्वीक्रियते, तद्वदेव परमाणूनां परस्परभेदज्ञापनाय, परमाणुरिति यथा परमाणुर्वर्तते तद्वदेव आकाशादयः ये आकाशादीनि यानि नित्यद्रव्याणि येषाम् अवयवाः न सन्ति तेष्वपि अयं विशेषः तिष्ठति। तदेव संग्रहकारेण उक्तं नित्यद्रव्यो वृत्तयो विशेषा स्त्वनन्ता एव इति अग्रे पंक्तिः मूले पंक्तिर्वर्तते। एवञ्च सर्वेषु परमाणुषु आकाशादि नित्यद्रव्येषु च परस्परं भेदज्ञापनाय यः पदार्थः कणादेन स्वीकृतः तस्य विशेष इति संज्ञा। अयमेव विशेषः संग्रहकारेण उक्तः नित्यद्रव्यवृत्तयो विशेषा स्तनन्ता एव इति निरूपितम्। इदानीं षष्ठं पदार्थं पश्यामः। एवञ्च क्रमेण द्रव्यनिरूपितं, द्रव्यस्य मया लक्षणमुक्तं, तस्य प्रथमतः निरूपणे किं बीजमिति उक्तं, गुणलक्षणम् एवं क्रियालक्षणं कर्मलक्षणं मया नोक्तं। सामान्यलक्षणं यद्यपि मया नोक्तं, परन्तु लक्षणेन उपपादनीयः यः अर्थः सः मया निरूपितः। सामान्यम् अनेकेषु समानेषु तिष्ठति, एकं भवति, इदमेव अग्रे सामान्यस्य लक्षणं ग्रन्थकारेण निरूप्यते। नित्यमेकम् अनेकानुगतं सामान्यम्।
नित्यद्रव्यवृत्तयो विशेषास्त्वनन्ता एव इत्यनेन विशेषस्य निरूपणं ग्रन्थकारेण कृतम्। अस्य लक्षणम् अग्रे स्वयम् अवशिष्टभागे अन्नंभट्टः निरूपयति। इदानीं षष्ठं पदार्थं पश्यामः, समवायः। इदानीं षष्ठं पदार्थं समवायं वयं पश्यामः। तत्र समवायज्ञानात् प्राक् सम्बन्धविषये किञ्चित् बोधनीयं भवति। तत्र अयमेकः हस्तः इति मन्यताम्, अयमपरः। इदानीं परस्परम् असंयुक्तौ इमौ हस्तौ यदा समीपम् आगच्छतः तदा वयं वदामः हस्तयोः संयोगः जातः। एवञ्च सम्बन्धः इति यः पदार्थः, अयं यः संयोगरूपसम्बन्धः, अयं लोके प्रसिद्धः। एकः अस्य पुत्रः, अयम् अस्य पिता इत्यादि व्यवहाराः भवन्ति। एकं यानं चलति चेत्, रेल् यानं चलति चेत् तत्र अग्रे तस्य शकटः भवति, प्रमुखशकटः, तस्य पृष्ठभागे अनेकाः वाहिकाः तेन सह चलन्ति। एवञ्च तेषां यः परस्परसम्बन्धः संयोगरूपः सः लोके प्रसिद्धः एव। तदेव इदानीम् उदाहरणे आदौ गृहीतं। हस्तयोः परस्परं विभक्तयोः यः सम्बन्धः भवति अयं संयोगः इति उच्यते। अयं संयोगः यः वर्तते सः लोकसिद्धः। इदानीं वयं तादृशं सम्बन्धं पश्यामः यस्य यौ द्वौ सम्बन्धिनौ तयोः परस्परं कदाचिदपि विभक्तयोः ज्ञानं न भवति, कदाचिदपि पार्थक्येन ज्ञानं न भवति। यथा संयोगस्थले अयं हस्तः गृहीतः, अयं हस्तः गृहीतः, अनयोः स्वातन्त्र्येण ज्ञानं भवति। परन्तु इदानीं समवायस्थले यदा वयं पश्यामः तत्काले तयोः सम्बन्धिनोः परस्परं विभक्तयोः ज्ञानं न भवति। तस्य सम्बन्धस्य संज्ञा शास्त्रकारैः कृता समवायः इति। अयं समवायः केषां भवति? तदुच्यते गुणगुणिनोः। गुणः गुणवान्, अयमेव गुणी इति उच्यते। क्रिया क्रियावान्, अवयवी अवयवः, एवं जातिः व्यक्तिः, एवं विशेषः नित्यद्रव्यम् इति एतेषां यः सम्बन्धः वर्तते सर्वत्र, अयं यः सम्बन्धः, यथा हस्तयोः संयोगः गुणः आसीत्, अस्माभिः उदाहरणे दृष्टः, तद्वदेव एतेषां परस्परं यः सम्बन्धः अस्यैव समवायः इति संज्ञा। तत्र इदं चिन्तनीयम्, इदं कथम् अनयोः विविक्तयोः ज्ञानं न भवति इति उदाहरणरूपेण पश्यामः। कश्चित् बालः अस्ति, तस्य श्वेतवर्णः न रोचते इति मन्यताम्। तस्मै श्वेतवर्णः न रोचते। तर्हि माता तस्य निकटे वदति, पिब इदं क्षीरं पिब इति वदति। सः किं वदति? मह्यं श्वेतवर्णः न रोचते। किं तस्य माता क्षीरविक्रेतुः निकटे इदं वक्तुं प्रभवति, श्वेतरूपं विहाय क्षीरं देहि? किं बालः अयं मातरं प्रति वक्तुं प्रभवति, इदं श्वेतरूपं विहाय क्षीरं मां देहि इति वक्तुं न प्रभवति। एवञ्च अयं यः श्वेतरूपं यः गुणः, अयं भवति गुणः। तस्य आश्रयः सः गुणः श्वेतरूपं यस्मिन् वर्तते तद्भवति क्षीरं, सः गुणवान् इति उच्यते। अनयोः परस्परं यः सम्बन्धः सः समवायसम्बन्धः। ययोः गुणगुणिनोः क्षीरस्य एवं तत्र विद्यमानं यत् श्वेतं रूपं, तयोः अस्माभिः पृथक्करणं, विभागः न कर्तुं शक्यते।
एवञ्च अनयोः परस्परं यः सम्बन्धः सः समवायसम्बन्धः। तद्वदेव क्रियास्थले पश्यतु, कश्चित् सर्पः बिलस्य द्वारि आगत्य स्थितः इति मन्यताम्। इदानीं सर्पस्तु तत्रैव द्वारि वर्तते, तन्निष्ठा क्रियैव एवम् अग्रे गता इति आलोचयितुं प्रभवामः वा? कदाचित् वयं न प्रभवामः। यदि क्रिया वर्तते तर्हि सर्प एव चलेत्, अन्यथा सर्पः यदि न चलति तर्हि केवलं क्रिया अस्माभिः न अवलोकयितुं शक्यते। यदि क्रिया वर्तते तर्हि क्रियावता सर्पेण सहैव चलति, सर्पेण सहैव भवति। चलति इति क्रिया चलति इति न वक्तव्यं, सर्पेण सहैव सा क्रियापि भवति। स्वातन्त्र्येण क्रियावन्तं विहाय क्रियायाः अवस्थितिर्नास्ति, तां वयं पृथक् कर्तुं न प्रभवामः। अतः क्रियायाः क्रियावतश्च यः सम्बन्धः अयमेव समवायसम्बन्धः। इदानीं तृतीयं स्थलं पश्यामः। अत्र अस्ति घटः, अवयवी अस्माकं घटः। द्वाभ्यां कपालाभ्याम् एकः घटः उत्पन्नः इति मन्यताम्। एकस्मिन् हृदे वयं तं घटं नीतवन्तः। सः घटः अस्माभिः जले पातितः। तत्र कपालौ तु जले निमग्नौ, घटस्तु उपरि तरति जले इति वयं सम्भावयितुं प्रभवामः? न प्रभवामः। एवमेव अन्यत्र उदाहरणानि पश्यन्तु। यः कश्चिद् अवयवी, एकं पटं स्वीकुर्वन्तु। सः पटः यदि अस्माभिः हृदे पातितः तर्हि तस्य तन्तवः सर्वेपि निमग्नाः जले, परन्तु पटस्तु उपरि सन्दरति जले इति आलोचयितुं प्रभवामः? न प्रभवामः। कुतः? अनयोः परस्परं विविक्तयोः ज्ञानं न सम्भवति। अयं यः पटः अथवा घटः अवयवी अस्ति, अयं स्व अवयवान् विहाय स्वातन्त्र्येण न स्थातुं प्रभवति। अतः पूर्वं यद् उदाहरणम् अस्माभिर्गृहीतं संयोगस्थलस्य, तत्र तस्मात् सर्वस्मात् तत्स्थलात् एतेषां सर्वेषां स्थलानां वैलक्षण्यं वर्तते। तत्र हस्तयोः भेदेन ज्ञानं सम्भवति। अयं हस्तः भिन्नः, अयं हस्तः भिन्नः इत्येवं रीत्या यथा विविक्तयोः ज्ञानं भवति, एतेषु स्थलेषु न भवति। इदानीम् अत्र अस्माभिर्दृष्टम् अवयवी घटः अवयवान् परित्यज्य न स्थातुं प्रभवति। एवं जातिव्यक्त्योरपि पूर्वेद्युः अस्माभिः घटे घटत्वं, पटे पटत्वम्, एवं सर्वासु मालासु मालात्वम् इति सामान्यं स्थापितं किल। इदं सामान्यमपि व्यक्तिं स्वस्य यः आश्रयः तम् आश्रयं विहाय न स्थास्यति। यथा अत्रापि पूर्ववद् उदाहर्तुं प्रभवामः। एकं घटं यदि वयं हृदे पातयामः तर्हि घटस्तु निमग्नः, परन्तु घटत्वजातिः जले सन्तरति इति न सम्भाव्यते। पटः निमग्नः, तत्र पटत्वजातिः उपरि सन्तरति इति न सम्भावयितुं प्रभवामः। इदं न सम्भवति। अतः जातिः आश्रयं विहाय न स्थास्यति। अतः अनयोः यः सम्बन्धः अयमपि समवायसम्बन्धः। अत्र कश्चन विशेषः वर्तते। श्वेतरूपं, श्वेतवर्णः अस्माभिः द्रष्टुं शक्यते। एवं गुणः, गुणवान् तदाश्रयः अस्माभिर्द्रष्टुं शक्यते। क्रिया अपि चलनरूपा अस्माभिर्द्रष्टुं शक्यते। एवं क्रियावान् सर्पः अपि अस्माभिः अवलोकयितुं शक्यते। अवयवी घटः, अवयवः कपालः, इदमपि वयं द्रष्टुं प्रभवामः। जातिः घटत्वम्, एवं व्यक्तिः घटः, अनयोः अपि अस्माकं चक्षुषा ज्ञानं सम्भवति। परन्तु अत्र यः विशेषः सद्यः अस्माभिः ज्ञातः, अस्य तु अयं विशेषः, विशेषस्य अयं विशेषः, अयं ऋषिणा उपदिष्टः, कल्पितः, अनुमितः। अयम् अस्माभिः चक्षुषा अयं द्रष्टुं न शक्यते। कुतः? परमाणुरेव द्रष्टुं न शक्यते। एवम् आकाशादयः यानि नित्यद्रव्याणि आकाशादीनि, तानि अपि अस्माभिः द्रष्टुं न शक्यन्ते। अतः
तत्र यः विशेषः सः ऋषिणा तेषां द्रव्याणां परस्परभेदज्ञानाय उपदिष्टः। अतः एतेभ्यः चतुर्भ्यः स्थलेभ्यः अस्य स्थलस्य अयं विशेषः वर्तते। अत्र यः समवायः वर्तते अयं ऋषिणा उपदिष्टः अस्माभिः। अयं विशेषः नित्यद्रव्यं कदाचिदपि न त्यजति। यदि नित्यद्रव्यं परमाणुं जले पातयामः इदं सर्वमपि कल्पयितुं वयं न शक्नुमः। अयम् अनुमितः ऋषिणा उपदिष्टः अयं पदार्थः विशेषः इति पञ्चसु स्थलेषु अयं भेदः वर्तते। इदानीम् एतादृशसमवायम् आदायैव साम्प्रदायिकाः अत्र आधाराधेयभावं यं पदार्थं निरूपयन्ति तम् आदाय किञ्चिदहं वक्तुमिच्छामि। तत्र अस्माभिः दृष्टं गुणः मया उपरि लिखितः, पश्यन्तु। एवं गुणवान् अत्र अधः उल्लिखितः अस्ति, क्रिया उपरि लिखिता, एवं क्रियावान् अधः, एवं अवयवी उपरि अस्ति, अवयवः अधः उल्लिखितः। एवमेव अनयोः स्थलयोरपि अत्र कश्चन सम्बन्धः वर्तते। अयमेव उच्यते अनयोः आधाराधेयभावः। गुणः एवं गुणवान् अनयोः यथा समवायसम्बन्धः वर्तते इति उक्तं तद्वदेव तयोः आधाराधेयभावः अपि वर्तते। इदानीं तम् आधाराधेयभावं ज्ञातुम् इदम् अस्माभिः उदाहरणं स्वीकर्तुं शक्यते। अत्र अयं रमेशः एकस्मिन् आसने उपविष्टः इति अस्माभिः उदाहरणं गृहीतमस्ति। अत्र पश्यन्तु, अयं रमेशः उपरि लिखितः, एवम् आसनस्य चित्रम् अस्माभिः अधः कृतमस्ति। अयं रमेशः एतस्य आसनस्य उपरि स्वस्य भारं निदधाति। रमेशः आसनस्य उपरि स्वस्य भारं निदधाति। एवम् इदम् आसनम् अस्य रमेशस्य भारं वहति। इदं तु लोकप्रसिद्धम्। अत्र रमेशः अस्य उपरि उपविष्टः इत्यस्य अमुमेव अर्थं वयम् अवगच्छामः। रमेशः भारं निदधाति, एवम् आसनं रमेशस्य भारं वहति। इदानीं यः भारं निदधाति तस्य शास्त्रे आधेयः इति व्यवहारः भवति। यः भारं निदधाति अस्य आधेयः इति संज्ञा भवति। एवं यः भारं वहति अस्य अधिकरणम् अथवा अस्माभिः अस्य आधारः इत्यपि संज्ञा दृश्यते। इदम् आसनम् आधारः इत्यपि व्यवह्रियते, एवम् अधिकरणम् इत्यपि व्यवह्रियते। अत्र इतोपि किञ्चित् चिन्तनीयं। पूर्वेद्युः यथा अस्माभिः घटे घटत्वमिति उक्तं, पटे पटत्वमिति उक्तं, तद्वदेव अयं रमेशः इदानीम् आधेयः जातः। अयं भारं यस्मात् निदधाति तस्मादयम् आधेयः अभूत्। तर्हि अस्मिन् आधेयता आयाति। यथा घटे घटत्वं पूर्वेद्युः उल्लिखितं तद्वदेव अस्मिन् रमेशे आधेयता इति एकः पदार्थः भवति। एवम् इदम् आसनमस्ति अधिकरणम् अथवा आधारः। अस्मिन् आसने अधिकरणता, यस्माद् इदम् अधिकरणं तस्मात् अस्मिन् आसने अधिकरणता इति एकः पदार्थः भवति। इदानीम् अत्र एवम् आलोच्यते, इदं रमेशे विद्यमानम् आधेयत्वम् अथा आधेयता। किमिदम् आधेयता नाम? तत्र एवं वर्णयन्ति, अहं भारं निदधामि इति रमेशस्य या आलोचना, अयं यः विचारः रमेशे तिष्ठति, अयं विचार एव, इयम् आलोचना एव आधेयता इति उच्यते। आसनमपि
एवं चिन्तयति, इदम् आसनम् अचेतनं किं चिन्तयितुं प्रभवति, न प्रभवति, परन्तु बालबोधनाय एवम् उपपादयन्ति, इदम् आसनम् अधिकरणं भारं वहति रमेशस्य, तस्मात् इदम् आसनं किं चिन्तयति, अहं रमेशस्य भारं वहामि इति चिन्तयति। एवञ्च आसने विद्यमानाया आलोचना अहं रमेशस्य भारं वहामि इति या आलोचना, इयम् आलोचनैव अधिकरणता इति उच्यते। एवञ्च रमेशे आधेयता वर्तते, एवम् आसने अधिकरणता वर्तते। अत्र चिन्तयतु, वर्तते इति यदा अस्माभिरुच्यते, रमेशे आधेयता वर्तते, आसने अधिकरणता वर्तते, इदं नैयायिकाः कथम् उपपादयन्ति, रमेशनिष्ठ आधेयता, आसननिष्ठ अधिकरणता। किं पदं प्रयुज्यते, निष्ठ। आसननिष्ठ अधिकरणता एवं रमेशनिष्ठ आधेयता इति निष्ठ इति पदेन अत्र कश्चित् पदार्थः कुत्रचित् वर्तते इति यदि वक्तव्यं तर्हि नैयायिकानां केन पदेन व्यवहारः, निष्ठ इति पदेन व्यवहारः। तथा च पूर्वोक्तरीत्या यदि घटे घटत्वं वर्तते तर्हि कथं वक्तव्यं, घटनिष्ठ घटत्वं, पटे पटत्वं वर्तते कथं वक्तव्यं, पटनिष्ठं पटत्वम् इति निष्ठ इति पदेन तत्र विद्यमानः वर्तमानः वर्ति इति पदार्थस्य विवरणं नैयायिकैः निष्ठ इति पदेन क्रियते। इतः परम् एतत् चिन्तनीयम्, अनयोः यदा आधाराधेयभावः अस्माभिरुक्तः, एवञ्च रमेशः आधेयः जातः, एवम् आसनम् अधिकरणम्, एवञ्च अनयोः यः भारं वहति, यः भारं स्थापयति, अनयोः यः परस्परं सम्बन्धः, अयं सम्बन्धः आधाराधेयभावः इति उच्यते। अत्रापि भवन्तः पश्यन्तु, तत्र आधेयता एवम् अधिकरणता एतौ द्वौ पदार्थौ इदानीं रमेशे आधेयता आगता, एवम् आसने अधिकरणता आगता। अनयोः निरूपित इति मध्ये मया उच्यते, निरूपित इति लिखितम् अत्र। इयं या आधेयता वर्तते, रमेशे विद्यमाना आधेयता, तस्याः एवम् आसने विद्यमानाया अधिकरणता, तस्याः परस्परं निरूप्य निरूपकभावः वर्तते। निरूप्य निरूपकभावो नाम इयम् आधेयता या वर्तते सा अधिकरणतां कथयति। वयं यदा पृच्छामः अयं रमेशः आधेयः इति उक्तौ, रमेशे आधेयता वर्तते, आधेयता इति उच्यते चेत् तर्हि अस्माकं झटिति कस्य उपस्थितिर्भवति, अधिकरणतायाः उपस्थितिर्भवति। एवञ्च यस्य पदार्थस्य ज्ञानेन झटिति अन्यस्य पदार्थस्य उपस्थितिर्भवति, तयोः परस्परम् अत्र निरूप्य निरूपकभावः, आधेयता इति उच्यते चेत् अधिकरणतायाः ज्ञानं भवति, झटिति स्मरणं भवति। एवम् अधिकरणता, इयम् आलोचना आसने विद्यमाना, इमां यदि जानीमः झटिति रमेशे विद्यमानाया आलोचना आधेयता रूपा, तस्याः ज्ञानं भवति। तस्मात् अनयोः आधेयतायाः एवम् अधिकरणतायाः अपि परस्परं निरूप्य निरूपकभावः, अयमेकः सम्बन्धः। यथा अत्र आधाराधेयभावः उक्तः, तद्वदेव अत्र एकः सम्बन्धः अस्ति, निरूप्य निरूपकभावः। इदानीम् इदं तथैव संस्थाप्य एतादृश निरूप्य निरूपकभावं यदि वयं स्पष्टीकुर्मः तर्हि पुनः तं सम्यक् अवगत्य सम्यक् गृहीत्वा पुनः आधाराधेयभावं
इतोपि सम्यक् जानीमः। इदानीम् इदम् उदाहरणं पश्यन्तु। तृतीयम् उदाहरणमस्ति निरूप्यनिरूपकभावबोधनाय। तत्र सम्प्रदाये कथं निरूपयन्ति निरूप्यनिरूपकभावं पश्यन्तु। तत्र व्यासमहर्षिः किम् उपपादयति, किं बोधयति अस्मान्? कृष्णलीलां निरूपयति इति मन्यताम्। व्यासमहर्षिः किं करोति? कृष्णलीलाम् अस्मान् प्रति बोधयति। सम्यक् अस्ति। इदानीं व्यासमहर्षिः भवति निरूपकः। यथा अत्र आसनम् अधिकरणं जातं तद्वदेव अयं व्यासमहर्षिः कृष्णलीलां यस्मान् निरूपयति तस्मात् व्यासमहर्षिः कृष्णलीलायाः निरूपकः। एवं कृष्णलीला व्यासेन निरूप्यते, तस्मात् कृष्णलीला भवति निरूप्या। कृष्णलीला भवति निरूप्या। एवञ्च पूर्वोक्तरीत्या यथा अस्माभिः उक्तं तत्र यः आधेयः भवति तत्र आधेयता, यः अधिकरणं भवति तत्र अधिकरणता। अयम् अभ्यासः कर्तव्यः। कश्चित् पदार्थः उल्लिखितश्चेत् तदुपरि ता इति शब्दं संस्थाप्य तत्र विद्यमानं धर्मं वयं निर्दिशामः। तद्वदेव व्यासः यदि कृष्णलीलानां निरूपकः तर्हि व्यासे भवति निरूपकता। एवं कृष्णलीलासु भवति निरूप्यता। कृष्णलीला निरूप्या, तस्मात् कृष्णलीलासु निरूप्यता। एवञ्च किं जातं? व्यासे यदि निरूपकता वर्तते, अस्माभिः अत्र निष्ठ इति पदं स्थापितं, तद् अत्रापि स्थापनीयम्। एवञ्च व्यासनिष्ठ निरूपकता इति अर्थः फलितः। व्यासनिष्ठ निरूपकता। एवं कृष्णलीलानिष्ठ निरूप्यता इति द्वयं लब्धं। यथा निष्ठ इति पदप्रयोगेण तत्र अस्माभिः आधारादेयभावस्थले कृतम्, अत्रापि निष्ठ इति पदप्रयोगेण अस्माभिः अयमेकः समुदायः, अयमेकः पदार्थानां समुदायः लब्धः। व्यासनिष्ठ निरूपकता, कृष्णलीलानिष्ठ निरूप्यता। इदानीम् अयमेकः चतुष्कोणः भवद्भिः अवलोकयितुं शक्यते। व्यासे निरूपकता, निरूप्यता एवं कृष्णलीला। पश्यन्तु, एकः अत्र चतुष्कोणः फलति। अमुमेव चतुष्कोणं वयम् अत्रापि कालान्तरेण पश्यामः। एकः चतुष्कोणः अत्र फलितः, व्यासनिष्ठनिरूपकता। इदानीम् अत्र यथा निरूपित इति उक्तम्, अत्रापि वक्तव्यं निरूपकता, निरूपित, निरूप्यता। एतावत्पर्यन्तं निरूप्यतापर्यन्तम् आगतम्। इदानीम् इतः प्राक् अस्माभिः उपरि पदार्थः वर्तते इति उपपादनाय निष्ठ इति पदं प्रयुक्तम्। इदानीं निरूप्यतापर्यन्तम् अस्माभिरागतमस्ति। इदानीम् इयं निरूप्यता कृष्णलीलायां वर्तते इति वक्तुं नैयायिकानां किं पदं भवति? आश्रयः। तथा च व्यासनिष्ठ निरूपकता, निरूपित, निरूप्यताश्रयः कृष्णलीला इति चतुष्कोणः फलितः। व्यासप्रभृति अस्माभिः उपक्रान्तं, निरूपकतायाम् आगतं। तत्र उपरि निरूपकता वर्तते इति वक्तुं निष्ठ इति पदप्रयोगः कृतः। पश्चात् अत्र तु अयं शरः वर्तते इति कृत्वा निरूपित इति पदं प्रयुक्तं। पश्चात् इयमत्र निरूप्यता वर्तते, तादृशनिरूप्यता कृष्णलीलायां वर्तते इति वक्तुम् आश्रय इति पदस्य प्रयोगः कृतः। तथा च व्यासनिष्ठ निरूपकता, निरूपित, निरूप्यताश्रयः कृष्णलीला। इदानीम् एवं न निर्बन्धः, किं व्यासप्रभृति कृष्णलीलायामेव गन्तव्यमिति विपरीतमपि वक्तुं वयं प्रभवामः। कथमित्युक्तौ, इदानीं यदि कृष्णलीलाप्रभृति उपक्रमः क्रियते तर्हि अत्र आश्रय इति अपगच्छति, अत्र निष्ठ इति अपगच्छति। किं भवति? अत्र निष्ठ इति भवति।
अत्र आश्रय इति आयाति। एवञ्च कृष्णलीलानिष्ठ निरूपकता निरूपित कृष्णलीलानिष्ठ निरूप्यता निरूपित निरूपकताश्रयः व्यासः इत्यपि इदानीं चतुष्कोणः फलति। एवञ्च कृष्णलीलायां या विद्यमाना निरूप्यता तया निरूपिताया निरूपकता ताश निरूपकतायाः आश्रयः भवति व्यासः इति निरूप्यनिरूपकभावः अनेन अस्माभिः साधितः। अत्र इतोपि उदाहरणाय इदं चतुर्थं मया अत्र उल्लिखितमस्ति। लोकेपि ससम्बन्धिकपदार्थानाम् एवं रीत्या उपपादनं दृश्यते। अत्र इदं चतुर्थम् उदाहरणं पश्यन्तु। इदं निरूपकता एवम् आधेयता अधिकरणता इति यद्यपि श्रोतुम् अस्माकं नूतनाः पदार्थाः, परन्तु एते अस्माभिः सर्वैरपि अनुभूयन्ते। अचिरात् पाठे उपक्रान्ते इतोपि अग्रे गते एते सर्वेपि अस्माभिः अनुभूयमानाः पदार्थाः इति तदा तदा अस्माभिः उपपाद्यते। परन्तु एते निरूपकता अधिकरणता आधेयता यथा शास्त्रे व्यवहृताः प्रसिद्धाः, लोकेपि एतादृशपदार्थाः एव अस्माकं व्यवहारपदव्यां वर्तन्ते। तस्य उदाहरणरूपेण मया इदम् उच्यते। अयं दशरथः रामस्य पिता, एवं रामः दशरथस्य पुत्रः, प्रसिद्धम्। इदानीं दशरथः यदि पिता अस्माकं या सरणिर्वर्तते तया रीत्या दशरथे किम् आयाति? पितृत्वम् आयाति। एवं रामः दशरथस्य पुत्रः, तर्हि रामे किम् आयाति? पुत्रत्वम् आयाति। एवञ्च दशरथे पितृत्वम् एवं रामे पुत्रत्वं। वयं यदि लोके व्यवहरामः दशरथः पिता इति यदि वदामः, तर्हि अनेन वाक्येन निराकाङ्क्षं ज्ञानं न भवति। झटिति अस्माकं प्रश्नः भवति, दशरथः पिता इत्युक्तौ कस्य? तदा वयं समाधानं वदामः रामस्य। एवं रामः पुत्रः इति यदि व्यवहारः कृतः, तर्हि झटिति प्रश्नः भवति, पुत्रश्चेत् तस्मिन् यदि पुत्रत्वं वर्तते कस्य? तदा समाधानं भवति दशरथस्य। एवञ्च अयं यः चतुष्कोणः सः लोकेपि प्रसिद्धः। नूतनान् अर्थान् नैयायिकाः न वदन्ति। एते केवलं पदार्थाः, एते संज्ञाः नूतनाः पदार्थाः लोकप्रसिद्धाः एव। संज्ञाः अस्माकं कर्णपति न वर्तन्ते तावदेव। परन्तु एतादृशपदार्थानाम् उपपादनम् अस्माकं लोकेपि कर्तव्यं भवति। दशरथनिष्ठ पितृत्वम् एवं रामनिष्ठ पुत्रत्वम् इति एतावदेव यदि उच्यते, तर्हि इतोपि अस्माकम् आकाङ्क्षा भवति दशरथनिष्ठ पितृत्वं केन निरूपितम्? इदं पितृत्वं कस्य? रामे यदि पुत्रत्वम् अस्ति कस्य इति प्रश्ने वदामः दशरथनिष्ठपितृत्वं रामनिरूपितम्। एवं रामनिष्ठपुत्रत्वं दशरथनिरूपितम्। एवञ्च यथा अत्र चतुष्कोणः अस्माभिर्लब्धः, तद्वदेव लोकेपि एतादृशचतुष्कोणं वयम् उपलब्धुं प्रभवामः। पश्यन्तु अत्रापि पूर्वदेव दशरथ, इदानीं पदं मया न लिख्यते, अस्माभिरेव अभ्यासः कर्तव्यः। दशरथ निष्ठ पितृत्व निरूपित पुत्रत्वाश्रयः रामः। राम निष्ठ पुत्रत्व निरूपित पितृत्वाश्रयः दशरथः। एवञ्च यथा अत्र अस्माभिः साकाङ्क्षाणां ससम्बन्धिकानां, ससम्बन्धिकं नाम एकस्य पदार्थस्य ज्ञानेन अपरस्य अवश्यम् आकाङ्क्षा भवति। इदं पितृत्वम् इदं पुत्रत्वं ससम्बन्धिकम् इति शास्त्रे व्यवह्रियते। तद्वदेव इयं निरूपकता इयं निरूप्यता, एतौ पदार्थौ अपि ससम्बन्धिकौ। तद्वदेव अस्माकम् इयम् आधेयता एवम् अधिकरणता अपि ससम्बन्धिकौ पदार्थौ। अत्र पश्यन्तु, वयं यदि अत्र यथा पृष्टं दशरथे पितृत्वं वर्तते चेत् कस्य इति यथा प्रश्नो भवति,
व्यासे निरूपकता वर्तते चेत् कस्य इति यदा प्रश्नः भवति तद्वदेव आसने अधिकरणता वर्तते इति यदा कश्चित् ब्रूते झटिति प्रश्नः भवति कस्य केन निरूपिता अर्थात् किन्निष्ठ आधेयता निरूपिता तदा समाधानं भवति रमेशनिष्ठ आधेयता निरूपिता इयम् आसन्निष्ठा अधिकरणता। इदानीं यदि आधेयतां लिखामः रमेशे आधेयता वर्तते निराकाङ्क्षज्ञानं न भवति झटिति प्रश्नः भवति रमेशे या आधेयता वर्तते सा केन निरूपिता तदा वदामः आसननिष्ठ अधिकरणत्व निरूपिता इति समाधानं भवति। एवञ्च इयम् अधिकरणता इयम् आधेयता एवं निरूपकता निरूप्यता पुत्रत्वं पितृत्वं पुत्रत्वं एते सर्वेपि ससम्बन्धिकाः तेषु यमलं भवति द्वयं द्वयं भवति आधाराधेयभावः निरूप्यनिरूपकभावः पितृत्वपुत्रत्वभावः इति एतेषां परस्परं सम्बन्धः भवति तेषां ससम्बन्धिकानां पदार्थानां तेनैव रूपेण उपपादनमपि शास्त्रे प्रसिद्धमस्ति। अत्र समवायनिरूपणप्रसङ्गे आधाराधेयभावनिरूपणं समारब्धं। तत्र यः भारं स्थापयति सः आधेयः तत्र आधेयता एवं यः भारं वहति तदधिकरणं तत्र अधिकरणता इति च अर्थः उपपादितः। इदानीं पश्यन्तु तेनैव प्रकारेण एतेषु पञ्चसु स्थलेषु वयम् एतादृशं चित्रं लिखितुं प्रभवामः। तत्र ये रूपादयः गुणाः वक्ष्यमाणाः ते सर्वेपि स्वभारं निदधति ते स्थापयन्ति गुणिनि एवं गुणी यः वर्तते द्रव्यं तत् गुणानां भारं वहति। तत्र भारमिति अग्रे गुरुत्वमिति एकः गुणः उच्यते। वस्तुगत्या गुरुत्वमेकः यदि गुणः सः रूपादिगुणेषु न भवति तस्मात् यः गुणः श्वेतं रूपं तद्भारं स्थापयति एवं गुणी यः सः भारं वहति इदं सर्वमपि यथावत् न ग्राह्यं। कुतः गुणेषु पुनः गुणः न भवति। पूर्वेद्यो अस्माभिः द्रव्यस्य गुणः लक्षणमिति उक्तं। यदि गुणेपि यदि गुरुत्वरूपः गुणः भवेत् तर्हि अस्माकं लक्षणम् अतिव्याप्तं स्यात् अन्यत्र गच्छेत्। अतः गुणे भारः वर्तते गुणः भारं स्थापयति इति सर्वमपि आधाराधेयभावबोधनाय अस्माभिः प्रयुज्यते न तु वस्तुगत्या तत्र कश्चित् भारः वर्तते एवं सः भारं स्थापयति इति न मन्तव्यं। किन्तु इदानीम् एतस्य सुष्ठु बुद्धौ आरोहाय अस्माभिः अयं भारः तस्य भारस्थापनम् अन्यस्य अधिकरणस्य भारवहनम् इदं सर्वमपि इदानीम् अत्र अस्माभिः उपपाद्यते। अत्र पश्यतु चित्रे गुणः आधेयः जातः पूर्वोक्तप्रकारेण तर्हि गुणे आगता आधेयता एवं गुणी पृथिवी गन्धः पृथिवी एवं जलम् इमानि सर्वाणि द्रव्याणि यानि वर्तन्ते तानि सर्वाणि अधिकरणानि तेषु अधिकरणता। पूर्वोक्तरीत्या निरूप्यनिरूपकभावं यदि ब्रूमः तर्हि गुणनिष्ठ आधेयता निरूपित अधिकरणताश्रयः गुणी। आश्रय इति पदं प्रयोक्तव्यं। यदा अधिकरणता वर्तते इति वक्तव्यं तदा आश्रय इति पदं प्रयोक्तव्यम्। एवम् उपरि वर्तते इति वक्तव्यं चेत् निष्ठ इति पूर्वे सद्यः इदानीं निरूपितं। तस्मात् यदि विपरीतं गुणिप्रभृति यदि आलोचनीयं तर्हि गुणनिष्ठ अधिकरणता निरूपित आधेयताश्रयः गुणः इति अयमर्थः अनेन चित्रेण निरूपितः। एवं सदि अतिरिक्तेषु चतुर्षु स्थलेषु एतादृशकल्पनां वयं यदि आलोचयामः तर्हि क्रियानिष्ठ आधेयता निरूपित अधिकरणताश्रयः क्रियावान्। क्रियावन्निष्ठ अधिकरणता निरूपित आधेयताश्रयः क्रिया
इति क्रियास्थले जातम्। एवम् अवयवी भवति घटः, अवयवः भवति कपालः, तथा च अवयविनिष्ठ आधेयता निरूपित अधिकरणताश्रयः अवयवः। अवयवनिष्ठ अर्थात कपालनिष्ठ अधिकरणता निरूपित आधेयताश्रयः घटः इति तृतीयस्थले वक्तुं प्रभवामः। इदानीं जातिस्थले व्यक्तिस्थले पश्यतु, जातिः अस्माभिः घटत्वं स्वीक्रियते, एवम् अथवा मनुष्यत्वं स्वीकुर्वन्तु, एवं व्यक्तिः मनुष्यः। इदानीं मनुष्यत्वनिष्ठ आधेयता निरूपित अधिकरणताश्रयः मनुष्यः, मनुष्यनिष्ठ अधिकरणता निरूपित आधेयताश्रयः मनुष्यत्वजातिः इति अत्रापि वक्तुं प्रभवामः। अत्र कथम् अयमर्थः वक्तव्यः? विशेषनिष्ठ आधेयता निरूपित अधिकरणताश्रयः नित्यद्रव्यम्, नित्यद्रव्यनिष्ठ अधिकरणता निरूपित आधेयताश्रयः विशेषः। एवञ्च इदं समवायस्थले एव भवति इति न मन्तव्यम्। अस्माकं यथा आधाराधेयभावः अस्माभिः अत्र रमेशस्य एवम् आसनस्य द्वयोर्मध्ये कः सम्बन्धः अस्ति? रमेशस्य आसनस्य सम्बन्धः संयोगसम्बन्धः। अस्मिन् स्थलेपि अयम् आधाराधेयभावः वर्तते। इदानीं पञ्चस्थलानि यानि गृहीतानि तानि तु समवायस्य स्थलानि। समवायः केषां केषां भवति इति निरूपणाय अस्माभिः उपक्रान्तं। तत्र समवायः यथा अस्माभिः उपपादितः तद्वदेव एतेषां यमलानाम्, एतेषां यद् द्वयं द्वयं वर्तते युगलम्, एतेषां युगलानामपि पञ्चानां परस्परं समवायः यथा वर्तते तद्वदेव आधाराधेयभावोऽपि वर्तते। एवं संयोगस्थलेपि आधाराधेयभावः वर्तते। इतोपि वयं कालिकसम्बन्धं पश्यामः, एवं स्वरूपसम्बन्धं पश्यामः वक्ष्यमाणेषु व्याख्यानेषु। तत्रापि इत्थमेव यदा कश्चित् सम्बन्धः प्रविष्टः, सामान्यतः संयोगः सद्यः अस्माभिः दृष्टः, समवायोपि निरूपितः, इतोपि कालिकसम्बन्धं पश्यामः, स्वरूपसम्बन्धं पश्यामः। एतेषु चतुर्षु स्थलेषु सर्वत्र अस्माभिः एतादृश आधाराधेयभावः अवश्यम् अधिगन्तव्यो भवति। एतावता अस्माभिः द्रव्यगुणकर्माणि गृहीतानि सामान्यतः। ततः सामान्यं जातिः सा उपपादिता। पश्चात् विशेषः किमर्थं स्वीकर्तव्यः इति परमाणुपर्यन्तं छेदनं कृत्वा, तत्र द्वणुकपर्यन्तम् इति वक्तं, परमाणुं दृष्ट्वा परस्परं शकलद्वयं कर्गजस्य दृष्ट्वा तयोः परस्परं भेदज्ञापनाय विशेषसंज्ञकः कश्चित् पदार्थः आवश्यकः इति अवलोकितं। पश्चात् समवायः आवश्यकः इति समवायः पञ्चसु स्थलेषु दृष्टः। ययोः सम्बन्धिनोः परस्परं विविक्तयोः ज्ञानं न सम्भवति, तयोः परस्परं सम्बन्धः समवायः इति पञ्चस्थलानि अस्माभिः दृष्टानि। ततः समवायानन्तरं सप्तमपदार्थः यः वर्तते सः अभावपदार्थः इदानीं निरूप्यते। संग्रहकारेण अभावश्चतुर्विधः, प्रागभावः, प्रध्वंसाभावोऽत्यन्ताभावो, अन्योन्याभावश्चेति इति निरूपितम्। अत्र संग्रहपङ्क्तिषु सामान्यनिरूपणे परं सत्ता अपरं द्रव्यत्वादीति एका पङ्क्तिर्वर्तते। परमपरञ्चेति द्विविधं सामान्यम् इति पङ्क्तिर्वर्तते। तां पङ्क्तिं यदा इतोपि सामान्यस्य विषये विशेषचर्चा भवेत् तदा तां पङ्क्तिम् अहं निरूपयामि। तत्र इदानीम् अभावश्चतुर्विधः इति उक्तं। प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः, अन्योन्याभावश्चेति।
अत्र प्रागेव अस्माभिर्निरूपितम् उद्देशग्रन्थाय संज्ञया निरूपणं क्रियते। एतेषां लक्षणानि स्वयं ग्रन्थकारः अग्रे वदिष्यति, परन्तु अस्माकं शास्त्रप्रवेशाय या साम्प्रदायिकैः रीतिः आदृता तां रीतिमादाय इदानीं वयं किञ्चित् अभावस्य विषये विद्मः। तत्र एकं पात्रं वर्तते, जलेन अर्धं पूरितमस्ति। कश्चित् पृच्छति किम् अत्र पात्रे जलं वर्तते, तदा सः वदति जले पात्रम् अर्धं पूरितमस्ति, अन्यः वदति अर्धं रिक्तमस्ति। एवञ्च एकस्याः एव स्थितेः कश्चित् वर्तते इति अनुवदति, कश्चित् अर्धं जलं नास्ति इति च वदति। तद्वदेव वयम् एकस्मिन् भूतले यदि रमेशो नास्ति इति जानीमः, वयं किं वदामः? अत्र रमेशः नास्ति, अस्मिन् भूतले रमेशः नास्ति इति वदामः। एतादृश अर्थमेव नैयायिकाः कथं वदन्ति? अस्मिन् भूतले रमेशस्य अभावः वर्तते, नास्ति इति अनुक्त्वा तादृश नया प्रतिपाद्यः नया बोधितः यः अर्थः अभावरूपः तमेव वाक्ये घटयित्वा अस्मिन् भूतले रमेशस्य अभावः वर्तते इति वदन्ति। एवञ्च अभावः नास्ति इति पदेन व्यवह्रियमाणः अस्माकं सर्वेषां ज्ञानविषयः भवति, परन्तु तस्य यत् कथनं, तस्य या उपपादनरीतिः, तस्य यत् समर्थनं, तत् दार्शनिकानां नैयायिकानां कीदृशं भवति, कीदृशविधं भवति, तदिदानीं वयं पश्यामः। तत्र भवन्तः पश्यन्तु, एकस्मिन् भूतले अहं तत्र पाठ अभ्यासवशात् सर्वदा लौकिकानि रमेशादीनि उदाहरणानि परित्यज्य घटः एवं पटः इमानि उदाहरणान्येव स्वीकरोमि। अत्र केवलं सौकर्यमेव हेतुः, तत्र घट एव उदाहर्तव्यः, पट एव उदाहर्तव्यः, रमेशो वा अन्ये पदार्थाः न उदाहर्तव्याः इति नाभिप्रायः। तत्र पाठसौकर्याय, उच्चारणादिसौकर्याय, लिखनसौकर्याय यत् उपयुज्यते तदादाय व्यवहारः सर्वोपि पाठे भवति, नैयायिकानां व्यवहारो भवति। यत्किमपि उदाहृत्य एते पदार्थाः सम्यक् अवगन्तव्याः इति एतावदेव तत्र तात्पर्यं वर्तते। एवञ्च अस्माभिः उदाहरणाय इदानीं घटः स्वीक्रियते। किञ्चित् पश्यन्तु, अस्मिन् भूतले यदि घटः वर्तते तर्हि वयं घटाभावं न जानीमः। एवं कस्मिंश्चित् भूतले यदि घटाभावः वर्तते तर्हि तत्र घटस्य ज्ञानं न भवति। एवञ्च घटः यावत्पर्यन्तं ज्ञायते घटाभावः न ज्ञायते तस्मिन् भूतले। एवं घटाभावः कस्मिंश्चित् भूतले वर्तते चेत् तस्मिन् भूतले घटः न ज्ञायते। एवं ययोः स्थितिर्भवति तत्र लोके वयं केन पदेन व्यवहरामः? घटः अस्ति चेत् घटाभावः नास्ति, घटाभावः वर्तते चेत् घटो नास्ति इति यदि लोके कस्मिंश्चित् स्थले अस्माकं दृश्यते तर्हि वयं केन पदेन व्यवहरामः? पश्यन्तु, अहम् अपरम् उदाहरणं गृह्णामि। जलं वर्तते चेत् वह्निर्न भवति, यदि वह्निर्वर्तते चेत् तत्र जलं नास्ति। तर्हि एतादृशम् उदाहरणं दृष्ट्वा झटिति वयं किं वदामः? वह्निजलयोः विरोधः वर्तते, वह्निजलयोः विरोधः वर्तते। एवञ्च ययोः एकत्र स्थितिर्न भवति तयोः परस्परं यः सम्बन्धः, परस्परं किमस्ति, तयोः विरोधः वर्तते इति वयं वदामः। एवञ्च जलस्य वह्नेश्च परस्परं किमस्ति? विरोधः वर्तते। तद्वदेव घटस्य एवं घटाभावस्य च परस्परं विरोधः वर्तते। यथा जलवह्न्योः एकस्मिन् स्थले स्थितिर्न भवति, एकस्मिन् अधिकरणे उभयोरपि भारवाहकम् एकं न भवति, एकस्मिन् अधिकरणे जलस्य वह्नेः
स्थितिर्न भवति तयोः विरोधः वर्तते। तद्वदेव एकस्मिन्नेव अधिकरणे घटस्य एवं घटस्य अभावः घटो नास्ति इति ज्ञानविषयः तयोः स्थितिर्न भवति। अतः तयोः किमस्ति परस्परं विरोधः वर्तते। घटस्य एवं घटाभावस्य च परस्परं विरोधः वर्तते। इदानीम् अस्मिन् उदाहरणे पश्यन्तु, अत्र घटे विरोधः वर्तते। कस्य विरोधः अयम्? अभावस्य विरोधः। यावत्पर्यन्तं घटः भवति भूतले तावत्पर्यन्तम् अभावं वयं न तस्मिन् भूतले गृहीतुं प्रभवामः। एवं कस्मिंश्चित् भूतले घटाभावः वर्तते, तर्हि घटाभावेपि एकः विरोधः वर्तते। अयं विरोधः कस्य? घटस्य। एवञ्च अभावस्य घटेन सह विरोधः वर्तते, एवं घटस्य अभावेन सह विरोधः वर्तते। अनयोः विरोधयोरेव शास्त्रकारैः संज्ञा कृता। तत्र व्यवहारसौकर्याय यः भावपदार्थः यः अस्ति इति व्यवह्रियते, घटः भावः, घटः अस्ति, एवं द्रव्यम् अस्ति, गुणः अस्ति, एवं कर्म अस्ति, सामान्यम् अस्ति, विशेषः अस्ति, समवायः अस्ति इति षट् पदार्थाः एते भावरूपाः। एवं अभावः कथं व्यवह्रियते? घटो नास्ति, जलं नास्ति, क्रिया नास्ति, सामान्यं नास्ति, समवायः नास्ति इति अभावस्य केन पदेन व्यवहारो भवति? नास्ति इति पदेन व्यवहारो भवति। एवञ्च तस्मादेव तर्कालङ्कारैः स्वग्रन्थे तर्कामृतनामके पदार्थः द्विविधा भावो भावश्च इत्यपि विभागः कृतः। एवञ्च द्रव्यप्रभृति समवायपर्यन्तं पदार्थानाम् अस्ति इति व्यवहारो भवति। तस्मात् ते सर्वेपि भावाः। एवम् अस्माकम् एते चत्वारः सर्वेपि अभावाः। तद्वदेव यः अत्र घटः भावपदार्थः अस्ति इति तस्य व्यवहारो भवति। एवञ्च भावे विद्यमानः यः विरोधः तस्य विरोधस्य प्रतियोगिता इति संज्ञा कृता। एवम् अभावे विद्यमानः यः विरोधः तस्य व्यवहारः अनुयोगिता इति कृतः। एवञ्च इदानीं द्वौ नूतनौ पदार्थौ आगतौ। सद्यः अस्माभिः आधेयता एवं अधिकरणता इति एकं युगलं दृष्टं। सत्यं तद्वदेव अत्रापि एकं युगलं वर्तते, पदार्थद्वयं प्रतियोगिता अनुयोगिता। तत्र यथा आधाराधेयभावः अस्माभिः निरूपितः, तद्वदेव अत्र प्रतियोग्यनुयोगी भावः इति इदानीं निरूप्यः विषयः। अत्र अस्माभिः अत्र अभ्यासः कृतः। उपरि वर्तते इति वक्तव्यं चेत् निष्ठ इति व्यवहारः कर्तव्यः। एवं भारं वहति इति वक्तव्ये आश्रयः इति पूर्वस्यैव अत्रापि अतिदेशः कर्तव्यः। तथा च घटनिष्ठ प्रतियोगिता अत्र निरूपित इति वक्तव्यं। निरूपित अनुयोगिताश्रयः अभावः। अभावनिष्ठ अनुयोगिता निरूपित प्रतियोगिताश्रयः घटः। घटनिष्ठ प्रतियोगिता निरूपित अनुयोगिताश्रयः अभावः। अभावनिष्ठ अनुयोगिता निरूपित प्रतियोगिताश्रयः घटः। एवञ्च घटे विद्यमानस्य विरोधस्य प्रतियोगिता इति नाम। एवम् अभावनिष्ठ विरोधस्य अनुयोगिता इति नामधेयं कृतम्। इदानीं विरोधविषये किञ्चित् चिन्तयामः। तत्र शास्त्रे विरोधस्य एवम् उपपादनं क्रियते, वध्यघातकभावः एवं सह अनवस्थानम्। वध्यघातकभावरूपः विरोधोऽपि भवति, एवं सह अनवस्थानरूपविरोधोऽपि भवति। इदानीं घटस्य एवम् अभावस्य कीदृशविरोधः इति ज्ञानाय अस्माकं विरोधस्य काचन प्रक्रिया ज्ञातव्या भवति। अत्र पश्यन्तु, विरोधः द्विविधः उक्तः, वध्यघातकभावः एवं सह अनवस्थानं। तत्र प्रकृत उदाहरणे पश्यन्तु, वध्यघातकभावः कस्मिन् स्थले भवति तत् पश्यन्तु।
एकस्मिन् वने प्रथमक्षणे बिलात् सर्पः बहिर्निष्क्रान्तः। प्रथमक्षणे सर्पः वर्तते, केवलं नकुलः अस्ति वा अत्र अस्मिन् क्षणे न वर्तते। इदानीं प्रथमक्षणे केवलं सर्पः अस्ति, द्वितीयक्षणं पश्यन्तु, द्वितीयक्षणे सर्पोऽपि वर्तते एवं नकुलः अपि वर्तते। इदानीम् अनयोः क्षण इति कञ्चन कालं वयं वदामः, स्थूलकालः सूक्ष्मकालो वा, तत्र एकस्मिन् काले कस्मिंश्चित् यः वध्यः यस्य नाशो भवति सः अपि वर्तते, एवं घातकः यः नकुलः, यः नाशयति सः घातकः, यः नश्यति सः वध्यः, एवं वध्योऽपि वर्तते एवं घातकोऽपि वर्तते। एकस्मिन् काले उभयोरपि स्थितिर्भवति। अस्मिन् क्षणे केवलं सर्पः अस्ति, इतः परम् अनयोः परस्परं युद्धम् अभूत्। तृतीयक्षणे अत्र सर्पः नास्ति, केवलं नकुल एव वर्तते, अत्रापि नकुल एव वर्तते। अस्मिन् वध्यघातकभावस्थले पश्यन्तु भवन्तः, तादृशः कश्चित् कालः भवति यत्र वध्यस्य घातकस्य च स्थितिर्भवति। उभयोरपि एकस्मिन् काले स्थितिः समवधानं यस्मिन् विरोधे भवति सः विरोधः वध्यघातकभावः इति उच्यते। अपरम् उदाहरणं भवन्तः आलोचयितुं प्रभवन्ति, एकः वह्निः अत्र वर्तते इति मन्यताम्। इदानीं जलं न अत्र आनीतं, केवलं वह्निरेव वर्तते। वह्नौ सति प्रथमक्षणे वह्निरेव वर्तते, यथा अस्माभिः सर्पः दर्शितः, अग्रिमक्षणे कश्चित् जलम् आदाय आगतः, अग्रिमक्षणे जलमपि वर्तते एवं वह्निरपि वर्तते। ततः यदा तदुपरि जलं पातितं तेन वह्निः नष्टः, तदग्रिमक्षणे केवलं जलं वर्तते, वह्निर्नास्ति। एवञ्च किं भवति, वध्यघातकभावस्थले प्रथमकाले प्रथमं पूर्वं वध्यः भवति, अथवा कदाचित् घातकोऽपि भवेत्, कदाचित् जलमेव नकुलेव वर्तते, तत्र सर्पः आगतः इत्यपि सम्भाव्यते। तत्र सर्वदा पूर्वं वध्ये एव भवति इति निर्बन्धो नास्ति, परन्तु अस्माकं वध्यघातकभावस्थले एतावदेव विशेषतः अवगन्तव्यं वर्तते। वध्यघातकयोः एकस्मिन् क्षणे एकस्मिन् काले यस्मिन् विरोधे समवधानं भवति, स्थितिर्भवति, सः सम्बन्धः सः विरोधः वध्यघातकभावः। अस्माकं सहानवस्थानरूपविरोधः यः भवति तस्मिन् स्थले एतयोः कस्मिन्नपि काले सह अनवस्थानं सह अवस्थानं न भवति। इदानीम् एतादृश अहिनकुलयोः स्थले वयं यदि घटम् एवम् अभावं स्थापयामश्चेत् अत्र प्रथमक्षणे अभावः, अस्मिन्नपि क्षणे अभावः, अस्मिन् क्षणे घटः भवति, अस्मिन् क्षणेपि घटः भवति। एवञ्च अभावस्य एवं घटस्य कस्मिन्नपि क्षणे समवधानं न भवति। अत्र पश्यन्तु, प्रथमक्षणे केवलम् अभावः वर्तते, द्वितीयक्षणेपि केवलं घटः अभावः वर्तते। किम् अत्र घटः आगतः, तेन घटेन अयम् अभावः नाशितः इति न भवति। अभावस्य इतः अनवस्थितिः एवं घटस्य अत्र आगमनम् इति उभयमपि एकस्मिन्नेव क्षणे भवति। तस्मादेव अयं विरोधः सह अनवस्थानम् इति उच्यते। घटस्य एवं अभावस्य यः विरोधः प्रतियोगिता अनुयोगिता रूपः तस्य कीदृशविरोधत्वं सहानवस्थानविरोधत्वं। कदाचिदपि अभावः एवं प्रतियोगी घटरूपः एकस्मिन् काले कदाचिदपि न भवतः। एवञ्च विरोधः अस्माभिर्दृष्टः वध्यघातकभावरूपः एवं सहानवस्थानरूपः। वध्यघातकभावः अहिनकुलयोः वह्निजलयोः वध्यघातकभावरूपः। भावस्य प्रतियोगिनः
अभावस्य अनुयोगिनः यः विरोधः सः सः अनवस्थानरूपः। तथा च प्रतियोगी अनुयोगी भावरूपः सम्बन्धः घटाभावस्थले घटस्य एवं अभावस्थले यथा अस्माभिः समवायस्थले आधाराधेय भावः ज्ञातः तद्वदेव अत्रापि प्रतियोग्यनुयोगी भावः ज्ञातव्यः। अत्र भवन्तः इदं कल्पयितुं प्रभवन्ति। पश्यन्तु, अत्र एव घटे प्रतियोगिता वर्तते इत्युक्तौ घटनिष्ठप्रतियोगिता। तर्हि प्रतियोगितायाः घटस्य च आधाराधेयभावोऽपि अत्र ज्ञातव्यः। एवम् अभावस्य अनुयोगितायाः आधाराधेयभावोऽपि अस्माभिः ज्ञातव्यः। तत्र एकं सम्बन्धं यदा वयम् अवगच्छामः तदा पूर्वं ये उपदिष्टाः सम्बन्धाः ते सर्वेपि सम्बन्धाः अत्रापि तदा तदा अस्माभिः अवलोकनीयाः। अन्यथा इदानीं प्रतियोग्यनियोगिभावस्थले आधाराधेयभावो नास्ति इति न। आधारादि यत्र यत्र कश्चित् कुत्रचित् वर्तते इति व्यवहारः जातश्चेत् तत्र आधाराधेयभावः आगतः। परन्तु प्रतियोगिता घटे समवायसम्बन्धेन वर्तते, एवं अनयोः समवायसम्बन्धः अथवा संयोगसम्बन्धः इति न भ्रमितव्यम्। एतयोः यः परस्परं सम्बन्धः स्वरूपसौन्यकः तम् अचिरादेव वयम् अवगच्छामः। तथा च इदं कथं वक्तव्यं? घटनिष्ठप्रतियोगिता निरूपित अनुयोगिताश्रयः अभावः। अभावनिष्ठ अनुयोगिता निरूपित प्रतियोगिताश्रयः घटः। अपरमेकम् उदाहरणं स्वीकुर्मः। अस्मिन् भूतले रक्तं रूपं नास्ति। कीदृशं ज्ञानं? भूतले रक्तं रूपं नास्ति इति अभावः। तर्हि रक्तरूपम् अस्य अभावस्य प्रतियोगी। यदि रक्तरूपम् आयाति चेत् रक्तरूपात्यन्ताभावः न ज्ञायते। तथा च रक्तरूपम् अभावस्य प्रतियोगी। रक्तरूपे प्रतियोगिता, रक्तरूपस्य अत्यन्ताभावे अनुयोगिता। तस्मात् रक्तरूपनिष्ठ प्रतियोगिता निरूपित अनुयोगिताश्रयः अभावः। अभावनिष्ठ अनुयोगिता निरूपित प्रतियोगिताश्रयः रक्तरूपम्। इदं पश्यन्तु, सर्वत्र चतुष्कोणं वयं सम्पादयामः, क्वापि चतुष्कोणं विरह्य अस्माकम् आलोचना न प्रवर्तते। पश्यन्तु, रक्तरूपनिष्ठ प्रतियोगिता निरूपित अनुयोगिताश्रयः रक्तरूपाभावः। रक्तरूपाभावनिष्ठ अनुयोगिता निरूपित प्रतियोगिताश्रयः रक्तं रूपम्। एवञ्च चित्रम् अनादायापि यदि वयम् इत्थम् आलोचयामश्चेत् अयं यः चित्रस्य प्रकारः वर्तते सः बालबोधनाय वर्तते। एतान् सर्वान् अर्थान् हित्वा वयं यदा जगतीतले यत्र कुत्रचित् अभावं पश्यामश्चेत् अस्य प्रतियोगिनम् आलोचयामः। सपदि यदि कश्चित् वदति अत्र घटत्वं वर्तते, घटत्वं जातिः, तस्यां जातौ तु क्रिया नास्ति, आकाशः अयं पदार्थः विभुपदार्थः, तस्मिन् विभुपदार्थे क्रिया नास्ति, झटिति अस्माकं तत्र अभावस्य ज्ञानेन भाव्यम्। घटत्वे क्रिया नास्ति, आकाशे क्रिया नास्ति, तर्हि अस्य नास्ति इति अवगम्यमानस्य अभावस्य प्रतियोगिनी का क्रिया। एवञ्च क्रियायां प्रतियोगिता, अभावे अनुयोगिता। तथा च क्रियानिष्ठ प्रतियोगिता निरूपित अनुयोगिताश्रयः क्रियाभावः। क्रियाभावनिष्ठ अनुयोगिता निरूपित प्रतियोगिताश्रयः क्रिया इति यत्र यत्र वयं नास्ति इति अवगच्छामः सर्वत्र झटिति अस्य अभावस्य नाशकः कः, कस्मिन् आगते सति अयम् अभावः अपोदितो भवेत् इति झटिति वयं यदि आलोचयामः तर्हि अस्माकम् अयं प्रतियोग्यनुयोगी भावः सुष्ठु अस्माभिर्गृहीतः इति वयम् अवधारयितुं प्रभवामः। सर्वदा कदाचिदपि उदाहरणं तत्त्वेन न ग्राह्यम्। अस्मिन्नेव स्थले यदि वयम् आलोचयामः घटाभावः गृहीतः इति मन्यताम्, घटाभावे अनुयोगिता, घटे प्रतियोगिता, एवं कदाचिदपि अर्थनिर्णयः न कर्तव्यः। अत्र किम् आलोचितं, किं तत्त्वं बोधितम्
इत्युक्तौ अनयोर्विद्यमानः सह अनवस्थानरूपः विरोधः। अयं सह अनवस्थानरूपविरोधः यत्र यत्र अवगम्यते, नास्ति इति बुद्धिः यत्र यत्र भवति, सर्वत्र एतादृशविरोधं वयं कल्पयितुं प्रभवामः। तत्र भावरूपे पदार्थे प्रतियोगिता, अभावरूपे पदार्थे अनुयोगिता, तयोः प्रतियोगिता अनुयोगितयोः परस्परं निरूप्य निरूपकभावः, आधाराधेयभावश्च यथा क्रिया अनिष्ठ प्रतियोगिता निरूपित अनुयोगिताश्रयः अभावः, इत्थं सर्वत्र आधाराधेयभावोऽपि अस्माभिः अवगन्तव्यः। तथा च यः सहनवस्थानरूपविरोधः अभावस्य स्थले सर्वत्र अवगन्तव्यः। इदानीं सामान्यतः अभावे गृहीते तस्य ये अवान्तरभेदाः वर्तन्ते, अभावो नाम किम् इत्युक्तौ प्रतियोगिसापेक्षः कश्चित् पदार्थः अस्य कश्चित् नाशको भवति। इदम् अत्रापि एवं न मन्तव्यं भवद्भिः, किं घट एव अभावस्य नाशकः, अभावः न घट एव अभावस्य विरोधी, अभावः न घटस्य विरोधी इति न मन्तव्यम्। अभावः यावत् पर्यन्तं भवति घटस्य अनुभवः न भवति। तस्मात् तयोरपि परस्परं विरोधः अभावस्यापि विरोधः वर्तते। केवलं संज्ञाभेदः कृतः, अभावे विद्यमानस्य विरोधस्य अनुयोगिता इति संज्ञा कृता। एवञ्च एतादृशविरोधे अवगते इतः परं सामान्यतः उपक्रमे एतेषां चतुर्णामपि पदार्थानां चतुर्णामपि अवान्तरविभागानां बोधनं क्रियते। प्रागभावः प्रथमतः लिखितः, तत्र इदं तस्य संज्ञा एव ज्ञायते, प्राग् अभावः, प्राग् विद्यमानः अभावः। कस्य प्राग् विद्यमानः अभावः इत्युक्तौ कार्यस्य प्राग् विद्यमानः अभावः। घटरूपं कार्यं स्वीकुर्मः। इदानीं यदि कुलालस्य गृहं वयं गच्छामः तर्हि तत्र जलं वर्तते, मृद् वर्तते, तत्र चक्रं वर्तते, तत्र चक्रे दण्डोपि स्थापितः, कुलालः चक्रं भ्रामयति, तत्र कपालः निष्पन्नः, तदा सर्वेषाम् अस्माकं किं प्रतीयते, अत्र घटो भविष्यति इति प्रतीतिर्जायते। किं तत्र घटः इदानीम् अस्ति? नास्ति। एवञ्च नास्ति इति प्रत्ययः तदा यद्यपि घटो नास्ति, परन्तु प्रतीतिः कीदृशी जायते, अत्र घटो भविष्यति इति प्रतीतिर्जायते। एतात् प्रतीतिर्नाम ज्ञानम्, अस्माकं ग्रहणं। वयं यद् अवगच्छामः तस्यैव यद् अवगमनम्, अस्माकं बुद्धिः, अस्माकं यद् ग्रहणं भवति अस्यैव प्रतीतिः, प्रत्ययः, एवं ग्रहणं, ज्ञानं, बुद्धिः इति पदैः व्यवहारो भवति। एवञ्च अस्माकं कीदृशं ज्ञानं भवति, अत्र घटो भविष्यति। एवञ्च अत्र घटो भविष्यति इति प्रत्यये विषयीभूतः अनेन प्रत्ययेन प्रकाश्यः यः पदार्थः, सः पदार्थः प्रागभावः। घटोत्पत्तेः पूर्वं प्राक् विद्यमानः अभावः प्रागभावः। द्वितीयं पदार्थं पश्यन्तु, तत्र एकः मुद्गरः, दण्डः, दण्डो वा मुद्गरो वा आनीतः, एकः घटः अत्र वर्तते, सः दण्डः तस्य घटस्य उपरि पातितः। इदानीं वयं वदामः घटोध्वस्तः। पूर्वं घटः आसीत्, अस्माकं सहनवस्थानं सर्वत्र भवता आलोचनीयं, भवद्भिः आलोचनीयं। प्रागभावस्थलेपि अत्र घटप्रागभावः अस्ति, अत्रापि घटप्रागभावः वर्तते। अत्र घटः उत्पन्नः, अत्र प्रागभावः अस्ति वा नास्ति। एवञ्च सहनवस्थानं सर्वत्र आलोचनीयं। क्षणद्वये घटप्रागभावः वर्तते, अस्मिन् तृतीयक्षणे घटः वर्तते, प्रागभावो नास्ति। एवञ्च अत्रापि विरोधाय प्राग् निरूपितः सहनवस्थानरूपः सः अत्रापि वर्तते। तद्वदेव मुद्गरपाते कृते, दण्डपाते कृते अस्मिन् क्षणे घटः अस्ति, अस्मिन् क्षणेपि घटः वर्तते। मुद्गरपाते कृते, दण्डपाते वा कृते अत्र घटध्वंसः भवति, अत्र घटः न भवति। तृतीयक्षणे घटः न भवति, केवलं घटध्वंसो भवति। अत्रापि वयं वदामः घटो नास्ति, परन्तु घटो नास्ति इति न व्यवह्रियते। कथं
वदामः इत्युक्तौ अस्माकम् अत्यन्ताभावोऽपि अत्र वर्तते वक्ष्यमाणः, परन्तु किं वदामः वयम् अत्र घटः ध्वस्तः घटोध्वस्तः इति व्यवहारो भवति। एवञ्च अनेन ध्वस्तः इति ज्ञानेन यः प्रकाश्यः सः पदार्थः ध्वंसः प्रध्वंसः, तस्य प्रध्वंसः। एवं प्रध्वंसाभावः अनेन पदेनापि तस्य व्यवहारो भवति। प्रध्वंसाभावः प्रध्वंसः केवलं ध्वंसः इत्यपि उच्यते। एवं नाशः, एतैः पदैः अस्य व्यवहारो भवति। एवञ्च मुद्गरादिपातानन्तरं यः घटादीनाम् अभावः प्रतीयते ध्वस्तः इति ज्ञानविषयः सः प्रध्वंसाभावः। इदानीम् अस्माभिः तृतीयः पदार्थः दृष्ट एव प्राक्, घटो नास्ति। नास्ति इति यः प्रतीयते सः अत्यन्ताभावः। इदानीम् अत्र कथं भवति, अस्य प्रत्यये किञ्चित् भवन्तः यदि अवधानं कुर्वन्ति तर्हि कीदृशं ज्ञानं भवति, भूतले घटो नास्ति। एवञ्च घटाभावः अत्र प्रतीयते। अस्य अयं घटाभावः कुत्र वर्तते, भूतले वर्तते। अयं घटाभावः भूतले वर्तते। तर्हि घटाभावस्य अधिकरणं जातं भूतलम्, एवम् आधेयः जातः अभावः, अस्य अभावस्य प्रतियोगी जातः घटः। अत्र पश्यन्तु, अयम् अत्यन्ताभावः कथं प्रतीयते, भूतले घटो नास्ति। एवञ्च यत् अभावस्य अधिकरणं तद् अधिकरणवाचकम्, अधिकरणस्य बोधनाय यत् पदं प्रयुक्तं भूतल इति पदं, ततः परं सप्तमी भवति। अस्माभिः सप्तमी विभक्तिः प्रयुज्यते। एवं यः अभावः अस्ति, यः अभावः तस्य प्रतियोगी यः घटः, तस्य यद् वाचकं पदं घट इति पदं, ततः परं प्रथमा प्रयुज्यते। भूतले घटो नास्ति, भूतले घटः नास्ति। एवञ्च यत्र अभावस्य यद् अधिकरणं, तादृश अधिकरणबोधकपदोत्तरं सप्तमी प्रयुज्यते। प्रतियोगिवाचकपदोत्तरं यत्र प्रथमा प्रयुज्यते तस्य अधिकरणं, तस्य सः अभावः अत्यन्ताभावः। तथा च कथम् अस्य बोधनं, भूतले घटो नास्ति। एतावत्पर्यन्तम् अस्माभिः यावन्ति उदाहरणानि गृहीतानि, तत्र भूतले घटो नास्ति, अत्र रमेशो नास्ति, एवं रूपे क्रिया नास्ति, आकाशे क्रिया नास्ति, यद्यद् अस्माभिः उदाहरणं गृहीतं सर्वत्र अधिकरणवाचकपदोत्तरं सप्तमी कृता, एवं प्रतियोगिवाचकपदोत्तरम् अस्माभिः प्रथमा विभक्तिः कृता। तस्मात् तानि सर्वाण्यपि अस्य अभावस्य यः अवान्तरविभागः अत्यन्ताभावः, तस्य अत्यन्ताभावस्य इमानि उदाहरणानि।